अभिनव विद्यातीर्थ स्वादि विद्वत्सभायाः अस्य शैक्षिकवर्षस्य इदं षष्ठं सत्रम् अत्र समारभ्यते। अस्मिंश्च सत्रे अस्माकम् आह्वानम् उररीकृत्य समागताः पूर्वमीमांसादि शास्त्रेषु कृतभूरिपरिश्रमाः विजय शर्मा महोदयाः अत्र राराज्यन्ते। तेषां सप्रश्रयं वयं स्वागतीकुर्मः। सभायाः प्रारम्भे वैदिकीं प्रार्थनां विधातुं कलाशालीयौ छात्रौ समाहूयेते। एवं दीपप्रज्वालनेन सभायाः शोभाम् अभिवर्धयन्तु इति गुरुचरणाः प्राचार्याश्च सादरं सम्प्रार्थ्यन्ते। ओम सोमंग्राजानं वरुणाम् अग्निमन्वारभामहे होवाहाय आदित्यं विष्णुं सूर्यं होवाहाय ब्रह्माणां च होवाहाय बृहावा पाति। ओम साधुवादाः समर्प्यन्ते। इदानीम् अस्मान् सर्वान् समवेतान् स्वागतीकुर्वन्तु इति कलाशालीय प्राचार्याः सम्प्रार्थ्यन्ते। श्री गुरुभ्यो नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। यथावत् अस्य मासस्य अभिनव विद्यातीर्थ स्वाति विद्वत्सभायाः उपक्रमः इदानीं प्रचलति। प्रतिमासम् इयं सभा प्रवर्त्यति इति सर्वविदितं। तत्र शृंगेरी श्रीचरणानां नक्षत्रे आरब्धा इयं सभा। अस्य नक्षत्रस्य किञ्चित् वैशिष्ट्यं विद्यते। तत्र नीतिशतके भर्तृहरिः वदति तन्मौक्तिकं जायते इति एकं वदति। स्वात्यां सागर मध्य पतितं तत् मौक्तिकं जायते इति। तत् जलं स्वात्यां स्वाति नक्षत्रे यदि शुक्ति मध्य पतितं शुक्तिकायाः मध्ये पतितं तदेव जलं मुक्ताफलं जायते इति वदति। तथा स्वाति नक्षत्रस्य वैशिष्ट्यं विद्यते। तद्वदेव अस्मिन् सदसि स्वाति विद्वत्सभायां ये छात्राः वाक्यार्थ विचारान् कुर्वन्ति तेषां भाविकाले मौक्तिकवत् विशिष्टं किञ्चित् स्थानम् अवश्यं भवति इति अस्माकं विश्वासः अस्ति। तथा दृश्यते एव। तादृश स्वाति विद्वत्सभायाम् अस्यां विशिष्ट अतिथित्वेन आगताः सन्ति, समाहूताः आगताः सन्ति विजयशर्मा महाभागाः। ते असिस्टेंट प्रोफेसर रूपेण संस्कृत विभागे कार्यं कुर्वन्तः सन्ति। सोलापुर यूनिवर्सिटी इति तत्र कार्यं कुर्वन्तः सन्ति। अस्माकं वस्तुतः साक्षादेव आगन्तुं तैः प्रयत्नः कृतः, तथापि अन्यतर चीटिका न प्राप्ता इति कृत्वा ह्यः सायङ्काले अस्माभिः आन्लैन् माध्यमेन इदं सदः भवतु इति अस्माभिः निश्चितं विद्यते। अतः स्वकीय कार्यादिकं त्यक्त्वा आन्लैन् माध्यमेन आगतवद्भ्यः तेभ्यः अस्माकं महाविद्यालय पक्षतः
विशिष्टं स्वागतं निवेदयामः। तेषां विषये बहु वक्तव्यं, तेषां परिचयः अस्माभिः इतः परं क्रियेत अस्माकं महेश्वर महोदयैः। अतः तेषां पुनः पुनः स्वागतं निवेदयामि। तैः अस्माकं मणिद्राविड आचार्याणां समीपे मीमांसा अधीता इति श्रुतं। तद्वत् अलङ्कारशास्त्रेपि ते नदीष्णाः इति श्रुतं। तेषां वाक्यार्थविचारप्रस्तावं श्रोतुं वयं सर्वेपि उत्सुकाः स्मः इति पुनः पुनः तेषां स्वागतीकरणे आनन्दम् अनुभूय अत्र आगतेभ्यः सर्वेभ्यः अन्येभ्यः आचार्येभ्यश्च प्राध्यापकेभ्यः तद्वत् छात्रेभ्यः विशिष्य वाक्यार्थं विदधातुं ये आगताः सन्नद्धाः छात्राः तेषाम् अपि स्वागतं निवेद्य स्वागतीकरणात् अहम् आत्मानं निवर्त्य पुनश्च एकवारं येभ्यः मीमांसा अलङ्कारादि शास्त्रेषु अपि एकवारं स्वागतं निवेद्य इतोपि सदः प्रवर्तयतु इति वासुदेवम् अभ्यर्थये। नमस्ते। सादरं धन्यवादाः व्याह्रियन्ते। अस्माकं विजयशर्मा महोदयाः अस्माकं सुहृदः यद्यपि मद्रपुरी नगरेण सम्बद्धाः आसन् किन्तु कलाशालया सह सम्बद्धाः नासन्। अत्रैव शास्त्रादिकम् अधीतवन्तः सन्ति। तेषां कृते तेषां किञ्चिदीषत् परिचयः अस्तु इति परिचयार्थं महेश्वर महोदयः सम्प्रार्थ्यन्ते। श्री गुरुभ्यो नमः। अतिथिवर्याणां सादरं प्रणामाः निवेद्यन्ते। एते अस्माकम् अत्यन्त सुहृत्सु प्रियसुहृत्सु अन्यतमाः भवन्ति। विजयशर्मा महोदयाः इति तेषां विजयजगदीशशर्मा इति पूर्णं नामधेयं वर्तते। सोलापुर वास्तव्याः भवन्ति। मुख्यः अंशस्तु प्राचार्यैः वासुदेवेन च उक्त एव। कः मुख्यः अंशः इत्युक्ते अस्माकं गुरुचरणानामेव निकटे एते मीमांसाशास्त्रे अध्ययनं कृत्वा विराजन्ते इत्ययमेव मुख्यः अंशः। प्रागेव गुरुकुले अधीत्य शुक्लयजुर्वेदे माध्यन्दिनशाखां संहितान्तम् अधीत्य अनन्तरम् एते महोदयाः तिरुपति विद्यापीठे ओपन यूनिवर्सिटी द्वारा MA आचार्य बिरुदं स्वीकृतवन्तः। तत्र विशिष्य साहित्यशास्त्रे MA प्राप्तम् एतैः। तत्रैव अनेके ग्रन्थाः अपि साहित्यग्रन्थाः लायि महोदयः इति एकेषां तत्रत्यानां स्वदेशस्थानां विदुषां निकटे साहित्यग्रन्थाः एतैः अधीताः वर्तन्ते। अनन्तरं देवदत्त पाटील् महोदयानां समक्षं गत्वा न्यायशास्त्रे प्रारम्भग्रन्थान् अधीत्य पुनः अत्रैव समागताः। एवञ्च एतद्देशेन सह एतेषां महान् सम्बन्धो वर्तते। मीमांसाशास्त्रम् अध्येतुम् अस्माकं गुरूणां निकटम् आगत्य कञ्चित् कालम् एते स्थितवन्तः सन्ति। इयं कलाशाला अपि तेषां परिचिता एव वर्तते। यद्यपि तैः पूर्णं ग्रन्थजातम् अध्येतुम् अत्रैव स्थित्वा अध्येतुं जीवने सन्दर्भो न लब्धः, परन्तु तत्र दृढां व्युत्पत्तिं सम्पाद्य इतः देशान्तरं स्वदेशं गत्वा तत्रैव गन्तव्यम् आपतितं। गत्वा तत्र उद्योगे प्रविष्टाः सन्तः एव पुनः अध्ययने अवशिष्टग्रन्थानाम् अध्ययनं अनुवर्तमानाः सन्ति। तेनाली परीक्षायां प्रवेशं कृत्वा तत्र परीक्षाः दत्त्वा प्रायेण अन्तिमपरीक्षापर्यन्तं समागताः वर्तन्ते इति अयं महान् विशेषः। तैः श्रीदत्तपुराणम् इत्यस्मिन् ग्रन्थे समीक्षात्मकम् अध्ययनम् इति शोधप्रबन्धं सज्जीकृत्य तत्र PhD बिरुदं प्राप्तमस्ति। बिरुदः प्राप्तो वर्तते। अन्यच्च इदानीं पुण्यपत्तनस्थे
पूर्वं तु पुण्यपत्तनस्थे तिलकमहाराष्ट्रविद्यापीठम् इत्यस्यां संस्थायां कार्यं कुर्वाणाः आसन्। इदानीं पुण्यश्लोक अहल्यादेवी होल्कर् सोलापुर यूनिवर्सिटी इत्यत्र असिस्टेण्ट् प्रोफेसर् रूपेण कार्यं कुर्वाणाः वर्तन्ते। अन्यत् यथा अन्ये विद्वांसः यथा कुर्वन्ति तद्वदेव शैक्षिकेषु कार्येषु शास्त्रीयेषु कार्येषु एवमेव विश्वविद्यालयद्वारा प्रवर्तमानेषु सेमिनार् वर्कशॉप कान्फरेन्स् इत्यादिषु कार्यक्रमेषु वाक्यार्थविचारेषु छात्राध्ययनादिकार्येषु एतादृशेषु कार्येषु निरन्तरं प्रवर्तमानाः सन्ति। एतादृशाः महोदयाः अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र समागताः इति महानयं प्रमोदः। अतः इतः परं तेषामेव वाक्यार्थविचारः भवतु इति कञ्चित् विषयम् अवलम्ब्य ते मीमांसाशास्त्रे वाक्यार्थं प्रस्तुवन्ति। नियमविधिलक्षणम् इति विधिरसायने विषयः स्वीकृतः इति चिन्तयामि। तत्रैव विचारं प्रस्तोष्यन्ति। तेभ्यः पुनः स्वपक्षतः स्वागतं व्याहृत्य विरमामि। नमस्कारः। श्रूयते? श्रूयते, सम्यक् श्रूयते। मद्रपुरी संस्कृतमहाविद्यालयस्य प्राचार्यान् प्रणम्य गुरुचरणारविन्दयोः नमस्कारं कृत्वा महेश्वरन् आचार्याणाम् एवं वासुदेवन् महोदयानां हरिहरन् आचार्याणां च महान् धन्यवादं समर्प्य यतोहि मया अस्यां सभायां वक्तव्यमिति मत्कृते महत् सौभाग्यं। यत्र मया इयं विद्या ज्ञाता अधीता गुरुचरणानां पुरतः किञ्चित् वक्तुम् अवकाशो लब्धः इति अहमेव स्वं महत् धन्यं मन्ये। अतीव इदमकृत्वा अहं प्रारभे। हर्षविशेषो जातः, अतः किञ्चित् कण्ठः अवरुद्धः, क्षम्यताम्। पूर्वमीमांसायां मन्त्राधिकरणे तत् प्रागेव सर्वत्र विधिविचारः अयं प्रवृत्तो वर्तते, त्रिविधविधिविचारः। विशिष्य च अत्र विधिरत्यन्तमप्राप्ते नियमः पाक्षिके सति तत्र चान्यत्र च प्राप्ते परिसंख्येति गीयते इति वार्तिकम् अवलम्ब्य सर्वत्र अयं विधिविचारः प्रवर्त्यते। त्रिविधानामपि अपूर्वनियमपरिसंख्याविधीनाम् अत्र स्वरूपं सङ्गृहीतम्। अत्र सर्वं सङ्गृहीतं न वा इत्यादिकम् आदायैव अयं विचारः प्रचलिष्यति, सर्वत्र प्रचलति। मया अद्य यः विषयः प्रस्तूयते अत्र, तत्र क्रमस्तु एवमस्ति। प्रथमतः सामान्यं लक्षणं विधाय तत्र एकस्मिन् उदाहरणे समन्वयं प्रदर्श्य पश्चात् कौस्तुभे यथा अत्र निवेशः कृतो वर्तते, कौस्तुभरीत्या किञ्चित् अस्य परिष्कारं कृत्वा कौस्तुभे एव विधिरसायनोक्तदूषणानाम् अनवकाशः इत्यनेन विधिरसायनोक्तदूषणानां संक्षेपेण स्वरूपं स्पृष्ट्वा कथं तेषाम् अत्र खण्डदेवाचार्योक्तलक्षणे प्रसरो न भविष्यति इति यथामति अहं प्रस्तोतुं प्रभवामि। मत्कृते अयम् अपूर्वो विषयः तत्र गुरुचरणैः विद्वद्भिश्च परीक्ष्य मया सम्यक् योजितं न वा इति वक्तव्यम्। अतः एवं क्रमेण अहं विषयं प्रस्तौमि। तत्र प्रथमतः नियमः पाक्षिके अत्यन्त अप्राप्तौ सत्याम् अपूर्वविधिः पाक्षिकी प्राप्तिर्भवति चेत् तस्य पाक्षिक अयोगव्यावृत्तौ नियमविधिः तत्र चान्यत्र च इति द्वयोः प्राप्तिर्भवति चेत् परिसंख्याविधिः इति सामान्यस्वरूपम् उच्यते। परन्तु नियमः पाक्षिके सति इत्यारभ्य व्रीहि न वहन्ति इति विधेः नियमविधित्वं यदुच्यते तत् कस्मादस्य नियमविधित्वं वक्तव्यमिति आदौ किञ्चित् चिन्तयामः। व्रीहीन् अवहन्ति इत्यत्र व्रीह्युद्देशेन अवघातो विधीयते। यदि अयं विधिर्न स्यात् चेत् का स्थितिः? अस्य विधेः सार्थक्यं वक्तव्यं, यतोहि अज्ञातज्ञापकत्वं विधेः भवितव्यं। कः अज्ञातांशः अत्र अनेन विधिना प्रस्ताप्यते इति द्रष्टव्यम्। अतः
यदि अयं विधिर्न स्यात् चेत् अयम् अवघातः अत्र प्राप्तो भवति वा अथवा अन्यत् किञ्चित् भवति यदर्थम् अयं विधिः प्रवृत्तः। तर्हि व्रीहीणां व्रीहिभिर्यजेत इति विधिना यागसाधनत्वम् अवगतम्। न हि स्वरूपेण व्रीहीणां यागसाधनत्वमस्ति, यतोहि यदाग्नेयो अष्टाकपालो अमावास्याञ्च पौर्णमास्याञ्च अच्युतो भवति इत्यादि विधिषु हविष्ट्वेन विनियोगो वर्तते, हविष्ट्वेन स्वीकारो वर्तते पुरोडाशस्य। तर्हि पुरोडाशस्य साक्षात् हविष्टुं वर्तते, व्रीहीणां तु परम्परया यागसाधनत्वम् इति निर्णयः कृतः। परम्परया यागसाधनत्वे प्राप्ते व्रीहीणां तण्डुलनिष्पत्तिद्वारकं तदस्ति। तर्हि तण्डुलनिष्पत्तौ तुषविमोकः अपेक्षते, तद्विना श्रपणादिकं न भविष्यति, पुरोडाशप्राप्तिर्न भवति। तर्हि तुषविमोकः अर्थप्राप्तः स तु अत्र न विधेयः। सः तुषविमोकः केनोपायेन कर्तव्यः? अत्र लोकसिद्ध उपायानाम् अनेकेषां प्राप्तौ तत्र अवघातोऽपि लोके दृष्टः तुषविमोकार्थम्, एवं नखविदलनम्, अन्ये च बहवः उपायाः लोकसिद्धाः उपायत्वेन दृष्टाः। तेषां सर्वेषाम् अत्र प्राप्तिर्भवति, परन्तु नियता एकस्यापि उपायस्य प्राप्तिर्न भवति। एकस्मिन् प्रयोगे एकमेव किञ्चित् वक्तुं कर्तुं शक्यते। तेषु उपायेषु अवघातोऽपि प्राप्तो भवति। एवञ्च व्रीहि न वहन्ति इति विधिर्यदि न भवति तर्हि अवघातस्य प्राप्तिः वर्तते। अतः व्रीहि न वहन्ति इति विधेः प्रयोजनम् अवघातप्रापणं वक्तुं न शक्यते। अतः किम् इत्युक्तौ पाक्षिकीया अवघातस्य प्राप्तिः आक्षेपेण तेनैव सह उपायान्तरप्रवृत्तौ पाक्षिकी अप्राप्तिरपि अवघातस्य भवति। इयं या पाक्षिकी अप्राप्तिः अयमेव अयोगः वर्तते। अयम् अयोगः एव अनेन विधिना व्यावर्तनीयः। एवञ्च अयोगव्यावृत्तौ अस्य विधेः तात्पर्यम् अस्ति। अयम् एव अपूर्वांशः व्रीहि न वहन्ति इति विधेः अस्ति। तस्मादेव अयं विधिः प्रमाणं भवति, यतोहि अज्ञातज्ञापकत्वम् एतादृशरूपम् अस्य वर्तते। एवं स्थिते व्रीहि न वहन्ति इत्यनेन अवघातः विधीयते, अवघात अयोगस्य व्यावृत्तिः भवति। इदमेव पाक्षिक अयोग व्यावृत्ति फलकत्वं नियमविधेः अस्ति। एतदुत्तरम् इदं तु जातं व्रीहि न वहन्ति इत्यत्र, परन्तु इतोपि अन्ये विधयः सन्ति यत्र नियमविधित्वम् इष्टम्। तेषां संग्रहाय अग्रे शास्त्रे विचारः प्रवृत्तः। पाक्षिक अयोगो यः वर्तते सः पाक्षिक अयोगः केवलं तन्मात्रविद्यप्रवृत्तिनिमित्तक एव भवति इति न, परन्तु अन्यादृशोऽपि दृष्टः। तत्रापि इयमेव स्थितिः। तस्य विधेः स्वरूप, तस्य विधेः विधित्वनिर्वाहाय नाम अज्ञातज्ञापकत्वनिर्वाहाय प्रयोजनं किञ्चित् वक्तव्यं। तच्च प्रयोजनं तन्मात्रविद्यप्रवृत्तिदशायां न लभ्यते। उदाहरणमस्ति व्रीहिभिर्यजेत यवैर्यजेत, उभयत्रापि नियमविधित्वं स्वीकर्तव्यम्। अत्र व्रीहिभिर्यजेत इत्यस्य यदि नियमविधित्वं वक्तव्यं चेत् पूर्वोक्तरीत्या पाक्षिकी अप्राप्तिः वक्तव्या। सा च पाक्षिकी अप्राप्तिः व्रीहीणां केवलं व्रीहिभिर्यजेत इति विध्यप्रवृत्तिनिमित्तका वक्तुं न शक्यते, यतोहि व्रीहिविधि अभावदशायां व्रीहिभिर्यजेत इति विधिर्नास्ति चेत् यवैर्यजेत इति विधिः अस्ति। तर्हि व्रीहिभिर्यजेत इत्यस्य नियमविधित्वं किमर्थं वक्तव्यमिति एकवारम् उक्त्वा अनन्तरं तत्र दोषं निरूपयन्तु। आमां व्रीहिभिर्यजेत इत्यस्य नियमविधित्वं किमर्थं वक्तमित्युक्तौ देवतोद्देशेन द्रव्यत्यागो यागः। तर्हि द्रव्यत्यागे यागस्वरूपे द्रव्यं प्रविष्टं वर्तते। यदि किञ्चित् न समर्प्यते विधिना चेत् आक्षेपेण यत्किञ्चित् द्रव्यं प्राप्नोत्येव इति स्थितिः। अतः एतद्विध्यभावेपि पक्षे व्रीहीणां प्राप्तिः अस्ति, परन्तु तत्रैव कश्चन अंशः वर्तते। केवलम् एतद्विध्यभावे एव अस्य प्राप्तिः वक्तुं न शक्यते, पाक्षिका प्राप्तिः वक्तुं न शक्यते, यतोहि द्रव्यविधयः सर्वेपि नियमविधयः इति सिद्धान्तः। यतोहि तत्र मूले इदमेव वर्तते, आक्षेपेण प्राप्तिः सम्भाव्यते।
तर्हि यवविधिः वर्तते व्रीहिविधिर्नास्ति अस्यां स्थितौ यवविधिना नित्यं यवानामेव प्राप्तिः क्रियते आक्षेपः प्रतिबध्यते इति कृत्वा व्रीहीणाम् आत्यन्तिकी अप्राप्तिरेव जायते न तु पाक्षिकी प्राप्तिः। अतः केवलव्रीहिविध्यभावे इदं प्रयोजनं न लभ्यते इति कृत्वा स्थितस्य गतिश्चिन्तनीया। अतः यवविध्यभावसहकृत एतद्विध्यभावः नाम विध्यन्तरा प्रवृत्तिसहकृत एतद्विध्यप्रवृत्तिनिमित्तकः यः पाक्षिकः अयोगः। अधुना यवविध्यभावे व्रीहिविध्यभावे च पूर्वोक्तरीत्या आक्षेपेण विकल्पेन द्रव्याणां प्राप्तिः वर्तते। तत्र यवस्यापि प्राप्तिर्भवति व्रीहीणामपि प्राप्तिर्भवति। इदानीम् इयमपि शङ्का वर्तते। एतत् विधिद्वयमपि न प्रवर्तते चेदपि द्रव्यम् आज्यं तु भवत्येव उत्सर्गतः विहितं द्रव्याज्यं वर्तते एव द्रव्यम्। आमां तर्हि तस्यापि अप्रवृत्तिर्वक्तव्या वा? सामान्यतः प्राप्तं द्रव्याज्यं तत्र सर्वत्र द्रव्यत्वेन यत्र अलब्धद्रव्यके यागे न परन्तु इदं तु श्रवणविद्याक्षिप्तोपादानगत तण्डुलप्रणाड्य अपेक्षते खलु। तत्र तु इदं द्रव्यम् अपेक्षते आज्यलाभेन पुरोडाशनिष्पत्तिर्न भवति। अतः व्रीहीणामेव अत्र तत्र धनद्रव्यस्यैव अपेक्षा। पुरोडाशनिष्पत्तिर्मास्तु इति आज्यमेव भवतु। आज्यं तर्हि श्रूयमाणस्य का गतिः? पुरोडाशः उत्पत्तिशिष्टः वर्तते तस्मात् तस्यैव उपादानद्रव्यम् आकाङ्क्षते इति। एवमेव इत्युक्ते उत्पत्तिशिष्टः पुरोडाशो न स्यात् तर्हि इयमेव स्थितिः। आद्यमेव उत्सर्गतः क्रियते। नाम एतद्विद्या अप्रवृत्तिदशायां किम् इत्येव खलु अस्माभिः विचार्यते। तर्हि एतद्विद्या अप्रवृत्तिदशायां यदि उत्पत्तिशिष्टं पुरोडाशं न स्यात् तर्हि आद्यमेव लभ्येत। एवं तर्हि एवं विधिद्वयाभाव नाम विध्यन्तरा प्रवृत्ति सहकृत एतद्विध्यप्रवृत्तिदशायां पाक्षिक अयोगः लभ्यते। तादृश पाक्षिक अयोग व्यावृत्तौ व्रीहिर्यजेत इत्यस्य सार्थक्यम् अस्ति। इतः परं अत्र भवति विधिरसायन शङ्काप्रवेशः। यतोहि भवता अनियमेन एकानेकविध्यप्रवृत्तिदशा स्वीक्रियते। तर्हि एवं अत्र आदौ कौस्तुभे एव इयं शङ्का कृता यदि पाक्षिकभेदानां नाम एतादृश अनेकेषाम् अभावानां भवता स्वीकारः क्रियते चेत् तर्हि विधिरसायने अव्याप्तिः अतिव्याप्तिश्च प्रतिपादिता तस्य अवकाशो भवति। अतः तद्वारणार्थं किञ्चित् परिष्कृतम्। अहम् आदौ अव्याप्तिम् एकाम् अतिव्याप्तिं च प्रदर्श्य खण्डदेवाचार्याणां निवेशम् उक्त्वा पश्चात् अत्र कथम् अन्ये 18 श्लोके ये दोषाः उक्ताः तेषां प्रसरो भवति इति प्रदर्शयामि। अव्याप्तिः प्रथमतः उच्यते यदि नियमविधिलक्षणे एकानेकविधि अप्रवृत्तिदशा स्वीक्रियते अनियमेन चेत् तर्हि यदि तन्मात्रविध्यप्रवृत्तिनिमित्तकपाक्षिकायोगव्यावृत्तौ तात्पर्यमित्युच्यते चेत् यद्यपि व्रीहीन् अवहन्ति इत्यत्र समन्वयो भवति परन्तु व्रीहिभिर्यजेत इत्यत्र तन्मात्रविध्यप्रवृत्तिनिमित्त अभावः पूर्वोक्तरीत्या न लभ्यते अयोगः। अतः अस्य नियमविधौ यदि एकस्यैव प्रवेशश्चेत् तत्र अव्याप्तिः। एवं परस्पराव्याप्तिः प्रदर्श्यते यदि विध्यन्तरा प्रवृत्ति सहकृत एतद्विध्यप्रवृत्ति निमित्तकः पाक्षिक अयोगः इत्युच्यते चेत् तर्हि यद्यपि व्रीहिभिर्यजेत इत्यत्र कार्यं भवति परन्तु व्रीहि न वहन्ति इत्यत्र अयोगे विशेषणं वर्तते विध्यन्तरा प्रवृत्ति सहकृत एतद्विध्यप्रवृत्ति निमित्तकत्वं। विध्यन्तरस्य अप्रसिद्धत्वात् तादृश विध्यन्तर अप्रवृत्ति सहकृत सहकारो न लभ्यते अस्य पाक्षिकायोगस्य इति कृत्वा विशेषणाभाव प्रयुक्त विशिष्टाभावः भवति। अतः अयम् अयोगः पाक्षिक अयोगः न लभ्यते इति कृत्वा तल्लक्षणम् अत्र अव्याप्तं भवति व्रीहि न वहन्ति इत्यत्र। अतः कथम् उभयसङ्ग्रहः इति सामान्यतः एका शङ्का। एवञ्च परस्पराव्याप्तिः। अधुना अतिव्याप्तिः दर्श्यते। अतिव्याप्तिरुक्ता अस्ति
नवमश्लोक अवतारिकायां उभयोः अन्यतरदिति वक्तव्यम्। एतद्विद्य अप्रवृत्ति निमित्तक विद्यन्तर एतद्विद्य अप्रवृत्ति निमित्तक अप्राप्तिः विद्यन्तर अप्रवृत्ति सहकृत एतद्विद्य अप्रवृत्ति निमित्तक पाक्षिकायोगः इत्यनयोरन्यतरत् तथैव अग्रे गत्वा तथैव कूटाभावं निवेश्य तथैव परिवृत्तं यत्र यस्मिन् उदाहरणे यादृश अयोगः लभ्यते तदादाय लक्षणसमन्वयः। अग्रे इयमेव रीतिः अनुसृता खण्डदेवाचार्यैरपि कूटनिवेशः यः कृतः तत्र इदमेव तात्पर्यं यस्मिन् स्थले यद् लभ्यते तेन लक्षणसमन्वयो भवति। आम् अतिव्याप्तिं वदामि। ध्रुवाज्यस्य विषये अतिव्याप्तिः उक्ता। चतुर्जुह्वां गृह्णाति, अष्टा उपभृति गृह्णाति, चतुर्ध्रुवायां गृह्णाति। एवम् आज्यत्रयम् उत्पन्नं तेषां प्रत्येकं विनियोगविधयः वर्तन्ते। यज्जुह्वां गृह्णाति प्रयाजेभ्यस्तत, यद्ध्रुवायां गृह्णाति यद उपभृत गृह्णाति प्रयाजानुयाजेभ्यस्तत सर्वस्मै वा एतद्यज्ञाय गृह्यते ध्रुवायाम् आज्यमिति ध्रुवाज्यं तत्र विनियुक्तं सर्वत्र। इदानीं भवता यदि अनियमेन एकानेकविध्यप्रवृत्तिनिमित्तकः पाक्षिकायोगः स्वीक्रियते चेत् यत् सर्वस्मै वा एतद्यज्ञाय गृह्यते यद् ध्रुवायाम् आज्यम् इति विधिः वस्तुगत्या परिसङ्ख्याविधिः अस्ति। कथम् इत्युक्तौ जौहवम् आज्यं प्रयाजे औपभृतं प्रयाजानुयाजयोः एवं विनियुक्तं वर्तते। तर्हि यस्मात् तद्वयम् उभयत्र विनियुक्तम् इति कृत्वा तद्व्यतिरिक्तयज्ञेषु अयज्ञेषु च सर्वत्र ध्रुवाज्यस्य परिशेषन्यायेन प्राप्तिः अस्ति। यतोहि अस्य द्रव्यसाकांक्ष सर्वत्र प्राप्तिः। द्रव्यसाकांक्ष यागो भवति चेदपि द्रव्यसाकांक्ष अन्या क्रिया भवति चेदपि यथा सदनकरणादिकम्। एवम् अस्य विधेः यद् ध्रुवायाम् आज्यम् इत्यस्य विधेः प्रापणं प्रयोजनं वक्तुं न शक्यते। यतोहि तत् परिशेषः द्रव्यकरणकं यत्किञ्चित् अन्यत् कर्म तत्रापि भवति वा द्रव्याज्यस्य प्राप्तिः? कथं भवति? यतः सर्वस्मै वा एतद् यज्ञाय इति अस्ति किल? आमां। तर्हि यज्ञसाधनद्रव्यं यदि अप्राप्तं तत्रैव किल वक्तव्यम्? एतद्विध्यप्रवृत्तिदशायां खलु सर्वत्र प्राप्तिः। किं विध्यप्रवृत्तिदशायां? सर्वस्मै वा एतद् यज्ञाय गृह्यते यद् ध्रुवायाम् आज्यमिति विध्यप्रवृत्तौ तथा भवति। एतत् तथा प्रवृत्तौ वा? एवञ्च अस्य विधेः प्रयोजनं यदि चिन्तनीयं चेत् एतद् विध्यभावं कृत्वा चिन्तया विचारः प्रवर्तनीयः। तथा सति यज्ञायज्ञ उभयत्रापि द्रव्यसाकांक्षस्थले प्राप्तिः। तादृशप्राप्तौ सत्याम् अयं विधिः प्रवर्तते चेत् सा प्राप्तिः परिशेषन्यायात् नित्याप्राप्तिः वर्तते। अत्यन्त अप्राप्तिरपि नास्ति, अत्यन्तप्राप्तिः वर्तते। एवञ्च सः परिसङ्ख्याविषयो भवति, अपूर्वविधिविषयो न भवति, नियमविधिविषयोऽपि न भवति। अतः परिसङ्ख्याविधिविषये एव भवति। एवञ्च अस्य परिसङ्ख्यात्वं स्वीकार्यम् इति वस्तुस्थितिः। परन्तु यदि अनेकविध्यप्रवृत्तिनिमित्तकः पाक्षिकायोगः स्वीक्रियते नियमविधौ चेत् एतेषां त्रयाणां विनियोगविधीनाम् अभावे परस्परं अतिव्याप्तिर्भवति। यतोहि ध्रुवाज्यस्य विषये एव चिन्तयामश्चेत् प्रयाजानुया यज्जुह्वां गृह्णाति प्रयाजेभ्यस्तत यद् उपभृति गृह्णाति प्रयाजानुयाजेभ्यस्तत इति यदि नास्ति द्वयम्, इदमपि नास्ति, सर्वस्मै वा एतद् यज्ञाय इति ध्रुवाज्यविनियोजकं वाक्यमपि नास्ति, तर्हि अनेकविध्यप्रवृत्ति दशा जाता। तथा च यागेषु प्रयाजादिषु यथा प्रयोजनाकांक्षाणां जौहवादीनां प्राप्तिः तद्वदेव ध्रुवाज्यस्यापि तत्र प्राप्तिः वर्तते नियमेन। एवं प्रयाज अनुयाज व्यतिरिक्त यागेष्वपि ध्रुवाज्यस्य प्राप्तिः वर्तते इति उभयत्रापि पाक्षिकी अप्राप्तिः वर्तते। पाक्षिकी अप्राप्तिः भवति चेत् तर्हि तदा अयं विधिः प्रवर्तते चेत् पाक्षिकायोगव्यावृत्तिरेव अस्य फलं लभ्यते। अतः अतिव्याप्तिः एवमपि प्रसरत्येव। तर्हि एतस्य वारणं कथं भवेत्? इयं वस्तुगत्या इयं सर्वापि शङ्का या अत्र श्लोके अवतारिकायां प्रदर्शिता, या च 18 श्लोके प्रदर्शिष्यते, अनयोः अव्याप्त्यतिव्याप्त्योः अस्माभिः एवम् अनुगमः कर्तुं शक्यते, दोषाणाम् अनुगमः। अव्याप्तयः सर्वाः अपि या प्रदर्श्यन्ते ताः सर्वाः अपि
अनुगमम् अकृत्वा नाम अनुगमः कर्तुं न शक्यते इति अननुगमम् उररीकृत्य अव्याप्तयः प्रवर्तन्ते। एवं याः अतिव्याप्तयः प्रदर्शिताः ताः सर्वाः पाक्षिकत्वस्य परिष्कारो न कृतः पाक्षिकत्वं कस्य इति कृत्वा प्रवर्तन्ते। मध्ये इदानीम् अहं ग्रन्थरीत्या गच्छन् अस्मि, अतः कौस्तुभे अस्य समाधानार्थम् एकं लक्षणमुक्तं, परिष्कारः कृतः। ये विदलनाद्युपायान्तर प्रसक्ति प्रसञ्जित यद्यत् प्रतियोगिक अभावकूटाभावत्वं शास्त्र तात्पर्य विषयतावच्छेदकता पर्याप्त्यधिकरणं तन्नियम विधित्वम्। इदानीं नियमविधित्वम्। प्रस्तुतस्थले अस्य अर्थः कः वर्तते इत्युक्तौ शास्त्रस्य तात्पर्यं सर्वदा नियमविधौ अयोगव्यावृत्तौ भवति। अयोगाश्च बहुविधाः सन्ति, अतः तेषां संग्रहाय अयोगानां कूटं सम्पादितं वर्तते। तत्र यथा उपायान्तरकरणप्रसक्त्या एकः अभावः प्राप्नोति अप्राप्तिः, तद्वदेव अकरणप्रसक्त्यापि भवति इति कृत्वा व्रीहिभिर्यजेत इत्यत्र विध्यन्तराप्रवृत्तिसहकृतः यः पाक्षिक अयोगः सोऽपि प्राप्नोति, उपायान्तरप्रवृत्त्यापि वक्तुं शक्यते। एवं विदलनादि उपायान्तरप्रवृत्त्या अवघातस्य यत् प्रतिबन्धि उपायः तत्प्रवृत्त्यापि अवघातस्य अभावः पक्षे प्राप्नोति। एतेषाम् उभयविध अभावानां संग्रहो भवति अनेन लक्षणेन। तर्हि एतादृश अभावकूटाभावे शास्त्रतात्पर्य विषयता वर्तते। तात्पर्य विषयतावच्छेदकता तस्मिन् अभावत्वे कूटाभावत्वे तदधिकरणं तादृश अभावत्वं। तादृश अभावत्वावच्छिन्न अभाव नाम अभावत्वविशिष्ट अभावस्य प्रतियोगि प्रतियोगिनी शास्त्रतात्पर्यं नाम विधिविषयः सः भवति। तदभावाभावे शास्त्रतात्पर्यम् इत्येव सर्वत्र नियमविधिः सम्पाद्यते। यतोहि अयोगव्यावृत्तौ अभावाभावः तात्पर्यो भवति, तत् प्रतियोगी अभावः तस्य प्रतियोगी यः वर्तते स विधीयते शब्दतः फलतः। इदम् आरम्भे एकं मया इदं कृतं। सर्वत्रापि फलतः एव एतेषां विधीनां नियमविधित्वं वा परिसंख्याविधित्वं वा वर्ण्यते। प्रायः शब्दतः अपि क्वचित् भवति। एवकारस्थले एव नियमस्य श्रौतत्वं तदपि न्यायसुधाकृद्भिः स्वीकृतं, परन्तु नै घटिते एवकार घटिते च श्रौतपरिसंख्या एव भवति इति अन्यो विषयः। एवञ्च एतादृशफलमेव सर्वत्र अयोगव्यावृत्तिरूपं नियमविधौ घटकीभूतं वर्तते। इदानीम् अनेन दूषणेन अनेन संग्रहेण पूर्वोक्तदूषणानां वारणं भवति। अतिव्याप्तिवारणं कथं भवति इत्युक्तौ जौघव किं ध्रौवाज्यस्य प्रापकविधौ तात्पर्यं वर्तते किं ध्रुवाज्यप्राप्तौ, क्षम्यतां, परिसंख्याविधिः अस्ति सः। अतः तद् किम् उपायान्तरनिवृत्तौ एव तात्पर्यं वर्तते। अतः तत् प्रापणे ध्रुवाज्यप्रापणे तात्पर्यं तस्य नास्ति इति कृत्वा तत्र शास्त्रतात्पर्यविषयतावच्छेदकता तद् अभावाभावत्वस्य नास्ति, ध्रुवाज्याभावाभावत्वस्य नास्ति इति कृत्वा तत्प्रतियोगिप्रतियोगिनः नियमो न, अपि तु तादृश अन्येषां तत्र व्यावृत्तिः क्रियते अयज्ञरूपाणां सदनकरणादीनां तन्निवृत्तौ एव तात्पर्यं वर्तते। अतः सदनाभावत्वावच्छिन्न नाम सदनाभावत्वस्य तत्र शास्त्रतात्पर्य अधिकरणतावच्छेदकता भवति। तस्य पर्याप्त्यधिकरणतावच्छेदकतायाः अधिकरणं सदनाभावत्वं भवति। सदनाभावः एवं तत्प्रतियोगिनः सदनस्य परिसंख्या भवति इति स्थितिः। अधुना विधिरसायने एतदुत्तरम् अत्र कौस्तुभे तु यद्धर्मघटितं लक्षणमुक्तं कूटप्रवेशे गौरवं वर्तते इति कृत्वा तेनापि अनेनापि च विधिरसायने ये अन्ये दोषाः उक्ताः तेषामपि वारणं सम्भाव्यते, भवत्येव मया योजितम् अस्ति। तत्र 18 श्लोके
विधिरसायने एतेषां सङ्ग्रहः कृतः नियमविधिशतं सङ्गृहीतुं न शक्यते इति कृत्वा कथं नियमविधीनाम् अनेकप्रकारत्वं वर्तते इत्युक्तौ अवघातस्थले व्रीहि न वहन्ति इत्यत्र अवघातः उपायः वर्तते। तर्हि भवता लक्षणे नियमः पाक्षिके सति इत्यत्र कस्य नियमः इत्यपि विशिष्य न निर्दिष्टम् एवं कस्य पाक्षिकत्वम् इत्यपि विशिष्य न निर्दिष्टम्। तर्हि कस्य नियमः इत्यत्र अवघातस्य नियमः इति अवघातस्थले अवघातः तुषविमोक उपायः वर्तते, अतः उपाय नियमः अस्ति। तर्हि उपाय नियमः इत्युच्यते चेत् तर्हि कार्यनियमे अव्याप्तिर्भवति। तस्य किम् उदाहरणम् इत्युक्तौ यद्योन्याङ्गायति तदुत्तरयोर्गायति इति विधिः बहुविधो वर्तते। तत्र यः सामविनियोगान्यथानुपपत्त्या ऋग्द्वयम् उत्तराऋग्द्वयं प्राप्तं वर्तते तद्विषये अयं केवलं कार्यनियमः अस्ति इति तत्र चिन्तितं। तस्य सर्वांशस्य निरूपणे क्लेशः भवेत्, नाम कालः अधिको गच्छेत्। अतः उत्तरयोर्नियमः क्रियते अनेन विधिना। उत्तरयोः किं प्रतिकार्यत्वम् इत्युक्तौ सामप्रतिकार्यत्वं वर्तते। ऋग् अभिव्यक्तिद्वारैव साम्नः स्तोत्रसाधनत्वं वर्तते। एकं सामत्रिचे क्रियते इति विधिना च त्रिचगानं प्राप्तं वर्तते। अतः त्रिचगाने अनियमेन उत्तरा तद्भिन्न ऋग्द्वयप्राप्तिः वर्तते। तदा च अनेन उत्तरयोः ऋचोः तत्र नियमः क्रियते। अयं वर्तते कार्यस्य नियमः। अधुना अत्र उपायनियमत्वं नास्ति, एवञ्च अस्य असङ्ग्रहः स्यात् यदि उपायनियमः इत्येव उच्यते चेत् अयम् अननुगमो जातः। भवतु तर्हि द्वयोः कार्योपाययोः नियमः इति सङ्गृह्यते चेत् अयम् अनुगमः क्रियते चेत् किं भवति, यत्र उभयनियमः वर्तते तस्य अन्यतरनियमे पुनः दोषः भवति। यथा यज्जुह्वां गृह्णाति प्रयाजेभ्यस्तत इत्यत्र जौहवस्य आज्यस्य नियमः क्रियते अनेन जौहवेदैव प्रयाजं भावयेत् एवं प्रयाजमेव भावयेत् इति। तर्हि अयं वर्तते उभयनियमः। यदि उपायनियमः एव एतद्नियमः एव इति उच्यते चेत् तर्हि यत्र उभयनियमः तस्य असङ्ग्रहो भवति। एवं रीत्या अयम् असङ्ग्रहः त्रिविधो प्रदर्शितः। अस्य अनुगमः कर्तुं शक्यते विद्युपात्तत्वविशेषणेन। विद्युपात्तस्य नियमः इति उच्यते चेत् तत्र उभयमपि विद्युपात्तं वर्तते। अवघातोऽपि उत्तराणामपि एवं जुह्वां गृह्णाति प्रयाजेभ्यस्तदिति प्रयाजानामपि जौहवस्यापि सर्वेषां विद्युपात्तत्वं वर्तते। परन्तु विध्यनुपात्तनियमे पुनः क्लेशः स्यात्। विध्यनुपात्तस्य नियमः कथमित्युक्तौ पुरोडाशं प्रथयति इति विधिना प्रथनं तु तत्र प्राप्तमेव वर्तते अर्थाक्षेपेण इति कृत्वा प्रथनविधाने तस्य तात्पर्यं नास्ति। अतः फलतः तत्र अध्वर्युकर्तृकत्व नियम एव तात्पर्यं स्वीकृतम्। एवं याजुर्वैदिकप्रायश्चित्तादिप्राप्तिः। तर्हि प्रथनस्य इदानीम् अयम् अनेन क्रियमाणः फलतः अध्वर्युकर्तृकत्वनियमः तस्य अध्वर्योः अथवा तत्कर्तृत्वस्य पुरोडाशं प्रथयति इति विधौ उपादानं नास्ति। एवञ्च विधिना क्रियमाणः अयं नियमः यद्यपि फलतः अध्वर्युकर्तृकत्वे पर्यवस्यति परन्तु विधौ तस्य अभावात् विध्यनुपात्तस्य अयं नियमः। तर्हि विद्युपात्तपदेन अस्य नियमस्य सङ्ग्रहो न स्यात्। अयं पुनः अननुगमः भवतु। विद्युपात्तस्य अयं नियमः कस्य वर्तते इत्युक्तौ विद्युपात्तस्य नियम्यस्य। एवमेव विद्युपात्त उद्देश्यस्यापि नाम नियम्यप्रतिसम्बन्धिनः अपि एकं स्थलं वर्तते यत्र नियमो भवति। तत्र उच्चैर्ऋचा क्रियते इत्यस्य इदम् उदाहरणं स्वीकृतम्। उच्चैर्ऋचा क्रियते इत्यत्र उपक्रमाधिकरणे ऋचा इत्यस्य ऋग्वेदेन विहित कर्म पुनः तत्र उच्चैस्त्वनिवेशो न भवति इति कृत्वा आनर्थक्य तदङ्गन्यायेन तदङ्गभूतमन्त्रे अवतारः। एवञ्च मन्त्ररूपस्य नियम्य प्रतिसम्बन्धिनः अत्र विध्यनुपात्तत्वं वर्तते। यतोहि ऋचा क्रियते इत्यत्र ऋक्पदस्य ऋग्वेदो अर्थः। एवं रीत्या नियम्य प्रतिसम्बन्धिनः नियमे विध्यनुपात्तस्य इदम् उदाहरणं भवति। अस्य पुनः असङ्ग्रहो भवेत्। एतदुभयानुगमाय एवम् एकैकमेव उच्यते चेत् द्वयोः एव भवति इत्यस्यापि व्रीहिभिर्यजेते इत्यत्र अपूर्वसाधनत्वलक्षणया किं भवति, संस्काराणां यवेषु प्राप्तिः भवति।
एवं तत्र यवानां संस्काराणां च व्रीहिर्यजेत इति विद्युपात्तत्वं नास्ति इति कृत्वा नियम्य तत् प्रतिसम्बन्धिनोः द्वयोरपि विध्यनुपात्तयोः नियमो वर्तते इति कृत्वा तत्रापि असङ्ग्रहो भवेत्। अन्यच्च भवता पक्षप्राप् नियमः पाक्षिके सति इत्युक्तं पाक्षिकत्वं यद् वर्तते तदपि न परिष्कृतं, कस्य पाक्षिकत्वम् इत्यादिकं किमपि नोक्तं। तर्हि अत्र एतदादायापि क्लेशः भवति। यदि सोमन्न विन्देत् पूतिकान् अभिशृणुयात् इत्यत्र पूतिकानां नियमः क्रियते, अयं नियमविधित्वेन इष्टः, परन्तु नियमो भवति पाक्षिकप्राप्तौ सत्यां। सोमाभावे सदृशन्यायेन सदृशसुसदृशन्यायेन सोमसदृशानामेव द्रव्याणां प्राप्तिर्भवति, पूतिकानां वस्तुगत्या मन्दसदृशत्वं वर्तते। अतः अयं न्यायः किं करोति, पूतिक आक्षेपं प्रतिबध्नाति। एवञ्च सुसदृशन्यायवशात् पूतिकानां पक्षेऽपि प्राप्तिर्नास्ति, अतः पाक्षिकप्राप्तौ नियमः इति वक्तुं न शक्यते अत्र। एवञ्च पाक्षिकप्राप्तौ एव नियमः भवति इति गतम्। एवं कस्यापि पाक्षिकत्वाभावेऽपि नियमः स्वीक्रियते हिरण्यगर्भः समवर्तताग्रे इत्यत्र। अयं मन्त्रः ऐन्द्राघारे विनियुक्तः क्लृप्तनियमादृष्टजनकत्वरूपलाघवं पुरस्कृत्य सर्वे द्रव्यविधयः नियमविधयः इति च पुरस्कृत्य अस्य निवेशः तत्र अस्ति। परन्तु अत्र हिरण्यगर्भः समवर्तताग्रे इत्यस्य लिङ्गात् कथमपि ऐन्द्राघारे प्राप्तिर्नास्ति, अतः केनापि प्रकारेण अस्य तत्र प्राप्तिः वक्तुं न शक्यते। एवञ्च पक्षप्राप्तस्यैव नियमः इत्यपि वक्तुं न शक्यते। अत्रापि सैव क्लेशः। यस्य कस्यापि पक्षप्राप्त्यभावे तर्हि अयमेव क्लेशः। इतः परम् अतिव्याप्तीनामपि एवमेव सङ्ग्रहः कृतः। अतिव्याप्तीनां संग्रहे पाक्षिकत्वं कस्य इति पुरस्कृत्य अयं दोषः प्रदर्श्यते। तत्र यदि विधेयस्य पाक्षिकत्वम् इत्युच्यते चेत् वैकृत अग्न्यादि विधिषु अतिव्याप्तिः उक्ता। अथातो अग्निम् अग्निष्टोमेनानु यजन्ति तमुक्थेन तमतिरात्रेण तन्विरात्रेण इत्येवं रीत्या एतेषां सर्वेषामपि विधीनां अग्निप्रापकत्वं स्वीकृतं वर्तते, अपूर्वविधित्वं च अस्ति। यतोहि तत्र चोदकतः पाक्षिकप्राप्तिं स्वीकृत्य तन्नियमविधित्वम् अत्र विधिरसायनकारैः न स्वीकृतम्। अग्रे गत्वा खण्डदेवाचार्यैः नाम कौस्तुभे अत्रापि एतेषां नियमफलकत्वम् अपि भवतु इति स्वीकृतम्, अतः वारणमपि तथैव भविष्यति। परन्तु विधिरसायनकारैः अत्र नियमफलकत्वं नाङ्गीकृतं, तदपेक्षया सन्निकृष्टं नाम अतिदेशेण पक्षे अग्नीनां तद्विकल्प उत्तरवेद्याश्च विकल्पेन प्राप्तिं संभाव्य तादृशविकल्पितस्य नाम पाक्षिकायोगस्य निवृत्तिरूप नियमकल्पनापेक्षया गुणकामप्राप्तिरूपं प्रयोजनमेव तैः पुरस्कृतं वर्तते, पशुकामश्चिन्वीत इत्यादि। तर्हि तदर्थम् अयम् अपूर्वविधिः इति वक्तव्यं। परन्तु अयम् अग्निस्सोमाङ्गं वा वेक्षताम् इत्यादि शास्त्रबलात्, समारोपणकालविधिशास्त्रबलाच्च यद्यग्निं चेष्यमाणाः सन्ति इत्यादि शास्त्रबलात् अस्य अग्नेः पाक्षिकत्वं वर्तते। उत्तरवेद्याः अपि अत्र निवेशो वर्तते इति कृत्वा उत्तरवेद्या अयं विकल्पितो भवति। वस्तुगत्या स्वभावेन विकल्पितो भवति, परन्तु उत्तरवेद्या सह अपि पाक्षिकत्वं भवति, यतोहि उत्तरवेदिस्तु भवत्येव, उत्तरवेदेः विकल्पो नास्ति, अतः उत्तरवेद्या पाक्षिकत्वं व्यवह्रियते। एवञ्च अस्य पाक्षिकत्वं वर्तते, विधेयस्य पाक्षिकत्वम् अस्मिन् शास्त्रे अस्ति। अतः अत्र अतिव्याप्तिः स्यात् अपूर्वविधिरूपे नियमविधिलक्षणस्य। भवतु तर्हि उद्देश्यस्य पाक्षिकत्वं भवतु। उद्देश्यस्य पाक्षिकत्वम् उच्यते चेत् रथन्तरे प्रस्तूयमाने सम्मीलयेदिति सम्मीलनविधौ अतिव्याप्तिः उक्ता। यतोहि सम्मीलन उद्देश्यस्य रथन्तरसाम्नः निमित्तत्वेन उद्देश्यत्वं, परन्तु तस्य बृहद्वा रथन्तरं वा पृष्ठं भवति इति शास्त्रबलात् विकल्पितत्वं वर्तते, विकल्पः वर्तते। एवञ्च उद्देश्यस्य पाक्षिकत्वं वर्तते, अयञ्च विधिः वस्तुगत्या अपूर्वविधिः अस्ति। तर्हि पुनः सैव क्लेशः, अपूर्वविधौ नियमविधिलक्षणं भवति उद्देश्यस्य पाक्षिकत्वम्। एवमेव
उभयस्य पाक्षिकत्वम् अपि भवति। रथन्तरसामा यदि रथन्तरसामा सोमः स्यात् ऐन्द्रवायवाग्रान् ग्रहान् गृह्णीयात् इत्यत्र रथन्तरं भवति इत्यादि शास्त्रबलात् रथन्तरस्य प्राप्तिः, पाठबलात् अग्रतायाः प्राप्तिः। अतः अयं विधिः रथन्तरं वा अग्रतां वा प्रापयितुं न प्रवृत्तः, अपि तु अग्रतायाः नैमित्तिकत्वम् अनेन विधिना सम्पाद्यते। तस्य च फलं पुनः किं वर्तते इत्युक्तौ अत्र आश्रयव्यावृत्तिः, आश्रयान्तरव्यावृत्तिः इति अरथन्तरसामसोम विकृतिरूप आश्रयान्तरव्यावृत्तिरेव फलं स्वीकृतं। वस्तुगत्या अयं परिसङ्ख्याविधिः अस्ति, परन्तु अत्र उद्देश्यस्य विधेयस्य च पाक्षिकत्वम् अस्ति। पाक्षिकत्वात् अस्मिन् परिसङ्ख्याविधौ नियमविधिलक्षणस्य अतिव्याप्तिः एवमपि दुर्वारा। एवमेव यदि विद्युपात्तस्य इत्युच्यते चेत् पूर्वोक्त त्रिषु अतिव्याप्तिः भवति, त्रयाणामपि विद्युपात्तत्वं वर्तते। एतद् निवारणाय एवं वक्तुं शक्यते, नियम्य पाक्षिकत्वमेव अस्माकम् इष्टम्। तर्हि प्रकृतत्रिष्वपि विधिषु कस्यापि पाक्षिकप्राप्तिर्नास्ति इति कृत्वा नियम्य पाक्षिकत्वमेव अस्माकम् अभीष्टमिति वक्तुं शक्यते। परन्तु नियम्यस्य नियमविधौ प्रवेशे आत्माश्रयदोषः उक्तः। तादृश आत्माश्रयदोषवारणार्थं नियम्य परिभाषा यदि क्रियते, नियम्यो नाम प्रकृतविद्धिफलाश्रयः, तर्हि अस्मिन्नेव स्थले यदि रथन्तरसामा सोमः स्यात् इत्यत्र विकृत्यन्तरव्यावृत्तिः कस्मात् जायते इत्युक्तौ आश्रयाणां व्यावृत्तिः अग्रतायाः जायते इति कृत्वा अग्रतायाः व्यावृत्त्याश्रयत्वरूप प्रकृतविधिफलाश्रयत्वम् अस्ति इति कृत्वा पुनः नियम्यत्वं तस्य आयाति। अतः अतिव्याप्तिस्तदवस्थैव। एतस्य वारणार्थं यस्य कस्यचित् पक्षप्राप्तस्य अप्राप्तांशपूरको विधिः नियमविधिः इति लक्षणं भवतु, एवमुच्यमाने तत्र दूषणम् उक्तं सत्यन्तदलं व्यर्थं नाम श्रुतांशो व्यर्थः, यतोहि अप्राप्तांशपूरको विधिर्नियमविधिर्भवतु। एतावतैव सर्वत्र समन्वयो भवति। अवघातादिस्थले अप्राप्तांशपूरकत्वम् अस्ति, परन्तु अप्राप्तांशपूरकत्वम् एव लक्षणम् इति यदि इष्टापत्तिः क्रियते तर्हि सार्वकाम्यविधौ अतिव्याप्तिः उक्ता। यतोहि यस्य कस्यचित् अप्राप्तांशस्य पूरणम् इत्येव अभिप्रेतं, तर्हि स्वर्गकामो यजेत ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्येन ज्योतिष्टोमसम्बन्धित्वेन स्वर्गस्य प्राप्तिः वर्तते। स्वर्गान्यफलानां प्राप्तिः नास्ति। स्वर्गान्यफलानां प्रापकं सर्वेभ्यो ज्योतिष्टोमः इति वाक्यं प्रापकं भविष्यति। अतः तेषां स्वर्गान्यफलानाम् अप्राप्तत्वं स्वीकृत्य तादृश अप्राप्तांशपूरकत्वं सार्वकाम्यवाक्यस्य वर्तते। इदं तु अनिष्टम्, अयं तु अपूर्वविधिः वर्तते। एतद् निराकरणाय इतोपि समयः अवशिष्टो वा? अहम् इतोपि अनुवर्तयामि वा? किञ्चित् अनुवर्तयितुं शक्यते। आम्, एवं पूरयन्तु, विवक्षितं पूरयन्तु। इतः परं अस्य व्यावृत्तये तत्र एकः निवेशो उक्तः, केवलम् अप्राप्तांशपूरकत्वं न, अपि तु विरोध्याक्रमणप्रयुक्त अप्राप्तप्रापकत्वम्। अप्राप्तिः कीदृशी अपेक्षते? विरोध्याक्रमणप्रयुक्त अपेक्षते। अधुना अस्य नाम सार्वकाम्यविधिना स्वर्गान्यफलानां या अप्राप्तिः, सा अप्राप्तिः कीदृशी वर्तते? तत्र प्रापकप्रमाणं नास्ति, अतः प्रापकप्रमाणाभावकृता इयम् अप्राप्तिः वर्तते। एतादृश अप्राप्तौ सत्यां प्रयोजनं नास्ति। प्रापकप्रमाणेन यदि तस्य पाक्षिकत्वं प्राप्यते तदा एव खलु अनेन विधना प्रवृत्तेन तद् अयोगव्यावृत्तिः भवति इति कृत्वा एतादृशस्थले दोषो न भवति। परन्तु पूर्वपक्षिणा अस्यापि कृते समाधानमन्विष्टं। कथम् इत्युक्तौ विश्वजिन्यायस्य पूर्वपक्षः स्वीकृतः।
विश्वजिन्यायपूर्वपक्षेण स्वर्गान्यफलानां सर्वेषामपि प्राप्तिः इदानीं प्रापकप्रमाणं नास्ति इति भवता उच्यते। प्रापकप्रमाणरूपेण मया किं विश्वजिन्यायपूर्वपक्षः आनीयते, विधिः अस्ति इति कृत्वा यत्किञ्चित् इष्टभाव्यकत्वं वक्तव्यं, तेन न्यायेन सर्वं अत्र फलं प्राप्नोति। इदं भवति प्रापकप्रमाणम्। इदानीम् अस्य विरोधि किम् इत्युक्तौ स्वर्गस्य अयं विधिर्नास्ति। ज्योतिष्ठोमेन स्वर्गकामो यजेते इत्यभावं कृत्वा चिन्तया एव स्वीकर्तव्यमस्ति। तर्हि विश्वजिन्यायसिद्धान्तः विश्वजिदधिकरणन्यायेन स्वर्गस्य प्राप्तिः सम्भाव्यते। एवञ्च द्वयोरपि इदानीम् एतद्विध्यभावे सम्भावितप्राप्तिः अस्ति। एवञ्च यदा सर्वकाम्यवाक्येन स्वर्गान्यफलानां प्राप्तिः क्रियते सा प्राप्तिः विरोध्याक्रमणप्रयुक्तप्राप्तिर्भवति। तर्हि विरोधिप्रमाणं तत्र विश्वजिदधिकरणं न्यायः सिद्धान्तः तेन प्राप्यते स्वर्गः, अतः विरोध्याक्रमणप्रयुक्त अप्राप्तिः अस्य वर्तते। एवञ्च अनेनापि निवेशेन भवतां दोषपरिहारो न भवति। तर्हि पुनः अत्र अप्राप्तिकरम्बितप्राप्तिकविरोध्याक्रमणप्रयुक्तत्वं पाक्षिकायोगे वर्तते। अयं निवेशः कुत्र इत्युक्तौ पूर्वत्र अप्राप्तौ विरोध्याक्रमणप्रयुक्तत्वं निवेशितमासीत्। अधुना विरोध्याक्रमणप्रयुक्तत्वे विरोधी यः वर्तते सः कीदृशो अपेक्षते इत्युक्तौ अप्राप्तिकरम्बितः अर्थात् पाक्षिकः। पाक्षिको यः विरोधी तेन विरोधिना या अस्य अप्राप्तिः सम्भाव्यते तादृश अप्राप्तांशपूरकत्वमेव अपेक्षितम्। अधुना स्वर्गस्थले सिद्धान्तरीत्या चिन्तयामश्चेत् विश्वजिदधिकरणेन स्वर्गप्राप्तिः, परन्तु सापि कदा भवेत् यदा वाक्ये श्रुतं न स्यात्। ज्योतिष्ठोमेन स्वर्गकामो यजेते इत्यनेन तु स्वर्गस्य नियता प्राप्तिः वर्तते। एवञ्च स्वर्गान्यफलानां विरोधी यः स्वर्गः सः कीदृशो अपेक्षते, अप्राप्तिकरम्बितः अपेक्षते। तादृश अप्राप्तिकरम्बितस्तु अयं न भवति, यतोहि वाक्येन नियतमयं प्रापितः। एवञ्च अप्राप्तिकरम्बितविरोध्याक्रमणप्रयुक्तत्वाभावः अत्र नास्ति इति कृत्वा अस्य विधेः पाक्षिकायोगव्यावर्तकत्वं नाम अप्राप्तांशपूरकत्वं वक्तुं न शक्यते, अतः दोषो नास्ति। परन्तु एतावता अस्य समाधानं भवति। परन्तु अस्य विश्वजिन्याय पूर्वपक्षेण खलु प्रथमतः आपत्तिः दत्ता। इत्युक्ते विरोध्याक्रमणप्रयुक्त अप्राप्तिः इति वक्तव्यं वा? विरोध्याक्रमणं नाम विरोधी सिद्धान्तन्यायः, विश्वजित् अधिकरणसिद्धान्तन्यायः। तस्य आक्रमणात् पूर्वं किं भवति? विश्वजिन्यायीय पूर्वपक्षानुसारेण सर्वेषां फलानां प्राप्तिः अस्ति। तदानीं स्वर्गस्य पाक्षिकी एव अप्राप्तिः। पाक्षिक अप्राप्तिकरम्बितप्राप्तिरेव स्वर्गस्य अस्ति पूर्वपक्षन्यायेन। विश्वजिदधिकरणपूर्वपक्षन्यायेन स्वर्गस्यापि भवति प्राप्तिः, परन्तु पाक्षिक अप्राप्तिकरम्बितप्राप्तिः अस्ति। परन्तु तावत् विवक्षणे विरोध्याक्रमणप्रयुक्तत्वं न भवति। एकेनैव शास्त्रेण यदि स्वर्गस्यापि प्राप्तिः स्वर्गान्यफलानामपि प्राप्तिः स्वीक्रियते चेत् विरोध्याक्रमणात् पूर्वम् अप्राप्तिश्चिन्तिता वा, विरोध्याक्रमण अनन्तरं चिन्तिता वा इति? अप्राप्तिस्तु अप्राप्तौ एव प्रथमतः विरोध्याक्रमणप्रयुक्तत्वं निविष्टम्। अप्राप्तौ निविष्टम्। तर्हि विरोध्याक्रमणप्रयुक्ता या अप्राप्तिः इत्युक्ते विश्वजिदधिकरणपूर्वपक्षन्यायेन किमर्थं सञ्चारितः इत्युक्तौ पूर्वत्र भवता खण्डनम् उक्तं स्वर्गान्यफलानां प्रापकं प्रमाणं नास्ति इति कृत्वा तत्र अप्राप्तिः वर्तते। सा तु न चलति, नाम तस्याः तदादाय एव अत्र दोषो न वक्तव्यः। अतः स्वर्गान्यफलप्रापकप्रमाणत्वेन विश्वजिन्यायपूर्वपक्षः आनीतः। एवं स्वर्गान्यफलप्रमाण स्वर्गस्यापि प्रापकं भवति तद् विश्वजिदधिकरणपूर्वपक्षन्यायः इत्युक्ते एवं भवति। स्वर्गान्यफलस्य इत्येव न, स्वर्गस्यापि भवति अविशेषेण। प्रापकं भवति, नियमेन स्वर्गस्य प्रापकं न भवति इत्येव। एवमेव। इदानीं सिद्धान्तन्यायेन यदा उच्यते अप्राप्तौ विरोध्याक्रमणप्रयुक्तत्वं निवेशितं, तदा एव मम स्पष्टता अस्ति। अप्राप्तौ यदा विरोध्याक्रमणप्रयुक्तत्वं निवेश्यते
तर्हि सिद्धान्तरीत्या खलु वक्तव्यम् विरोध्याक्रमणं नाम सिद्धान्तन्याये उपस्थितिरेव विरोध्याक्रमणं नाम अस्य अप्राप्तौ इत्युक्ते स्वर्गफलस्य अप्राप्तौ विरोध्याक्रमणं वक्तव्यम् तर्हि स्वर्गस्य अप्राप्तौ स्वर्गरूपफलस्य अप्राप्तौ विरोध्याक्रमणं नाम पूर्वपक्षन्याये एव विरोधी इदानीं तर्हि विरोधी विश्वजन्याये पूर्वपक्षः स्वीकर्तव्यः तत्र अतएव मम तर्हि स्वर्गस्य अप्राप्तिर्नास्ति विश्वजित् न्यायोपस्थितिरेव इदानीं विरोध्य आक्रमणम् इति स्वीक्रियते तेन विश्वजिदधिकरणपूर्वपक्षन्यायेन अविशेषेण स्वर्गस्यापि प्राप्तिर्भवति पाक्षिके अप्राप्तिर्जाता तर्हि पाक्षिक अप्राप्ति करम्बिता एव इयं प्राप्तिः सत्यं तर्हि नियमेन न प्राप्यते विश्वजिदधिकरणपूर्वपक्षन्यायेन स्वर्गस्य प्राप्तिश्चेत् नियमेन न प्राप्यते तर्हि पाक्षिक अप्राप्ति करम्बिता एव इयं प्राप्तिः पूर्वपक्षन्यायेन वर्तते भवतां निरूपणाय अस्ति एवं ययोर्द्वयोः विरोधित्वं तयोर्द्वयोरपि प्रापकप्रमाणभेदोऽपि अपेक्षते अस्य शास्त्रं तस्य आक्षेपः अवघातस्थले यतोहि अनेन यदा पाक्षिक अयोग व्यावर्तनीयः तदा पाक्षिक अयोग संपादकं यत् शास्त्रं तस्य तदिदमेव शास्त्रमिति वक्तुं न शक्यते नो चेत् विधिवैयर्थ्यं सत्यं दूषणं कुत्र नीतम् इति किञ्चित् अस्पष्टं जातं तस्मात् पृष्टं तावत् दूषणं कुत्र नीतम् इदानीं किं कृतं विरोधे इदानीम् अग्रिम नाम मया अतिव्याप्तिः पुनः वक्तव्य वा अपूर्वविधौ अतिव्याप्तिः सार्वकाम्यविधौ अव्याप्तिः उक्ता ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यस्मिन् अपूर्वविधौ अव्याप्तिर्वक्तव्या ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र नोच्यते सार्वकाम्यं सर्वेभ्यो तत्र अतिव्याप्तिः उच्यते यतोहि अप्राप्तांशप्रापणं वर्तते तस्य अपूर्वविधित्वं वक्तव्यं वा अस्त्येव सः अपूर्वविधिः सर्वेभ्यो सत्यं तस्य स्वर्गांशे अपूर्वविधित्वं वक्तव्यं वा इतरफलांशे खलु अपूर्वविधित्वं वक्तव्यं स्वर्गांशे तु प्रापकं मानान्तरमस्ति अस्ति इति कृत्वैव तदप्राप्तांश पूर्णमनेन क्रियते इति कृत्वा नियमविधिः नास्ति नास्त्येव इदानीं सार्वगाम्यवाक्यम् अपूर्वविधिः इति स्वीकृत्य तत्र अतिव्याप्तिर्वक्तव्या खलु आमाम् केन अभिप्रायेण अपूर्वविधिः इति केन अभिप्रायेण सः अपूर्वविधिः वर्गान्यफलानां ज्योतिष्टोमसम्बन्धम् अप्राप्तं प्रापयति सम्यक् इति कृत्वा अपूर्वविधिः इति वक्तव्यम् कथम् इदानीं निरूपणं तर्हि अयम् अपूर्वविधिः अस्ति परन्तु भवता नियमविधिलक्षणे निविष्टम् अप्राप्तांशपूरकत्वं कस्य अप्राप्तिः वा इत्यादिकं किमपि नोक्तं तर्हि ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्येन ज्योतिष्टोमस्वर्गयोः यः सम्बन्धः ज्ञाप्यते तदतिरिक्त स्वर्गान्यफलानां पश्वादीनां प्रापकं सर्वेभ्यो ज्योतिष्टोमः इति शास्त्रं भवति अयञ्च अप्राप्तांशपूर्णं तत् शास्त्रेण यः अप्राप्तांशः सः अंशः अनेन सर्वेभ्यो ज्योतिष्टोम इति वाक्येन पूर्यते इति कृत्वा अप्राप्तांशपूरकत्वात् अपूर्वविधौ नियमविधिलक्षणस्य अतिव्याप्तिः समीचीनं खलु गुरुचरणः अनन्तरं निवेशः कृतः विरोध्याक्रमणप्रयुक्तत्वम् अप्राप्तौ इति आम् वारणार्थं तदुच्यताम् एकवारम् एतस्य वारणार्थं भवता या स्वर्गस्य अप्राप्तांशपूरकत्वं यद् एतस्य वारणार्थम् अग्रे निवेशितं वा आपतनार्थं न सम्यक् इदानीम् एतादृश अतिव्याप्तिवारणार्थं विरोध्याक्रमणप्रयुक्तत्वम् अप्राप्तौ उक्तम् तर्हि भवतां स्वर्गादीनां या अप्राप्तिः भवता उच्यते
ज्योतिष्टोमेन स्वर्गकामो यजेते इत्यनेन स्वर्गः प्रापितः तदन्यफलानाम् अप्राप्तिः अस्ति इति कृत्वा तत् पूरयति इति सा अप्राप्तिः प्रमाणाभावकृता प्राप्तिः न तु विरोध्याक्रमणप्रवृत्ता प्राप्तिः। कुतः इदानीं पूर्वोक्तरीत्या चेत् विश्वजनधिकरणे पूर्वपक्षन्याय एव विरोधी इति स्वीक्रियते चेत् तादृशविरोध्याक्रमणप्रयुक्ता खलु सा प्राप्तिः। तदेव इतः परं भविष्यति। तेन तदादाय एव अतिव्याप्तिः पुनः प्रदर्श्यते। इदानीं तु एतावदेव वारणं शास्त्रान्तरं न विद्यते, नाम प्रमाणाभावकृता इयम् अप्राप्तिः, अतः प्रमाणं किञ्चित् वक्तव्यं। तदा तेन प्रमाणार्थं विश्वजिदधिकरणं पूर्वपक्षन्यायः आनीतः। सः स्वर्गान्यफलानां प्राप्तिं कारयति। सिद्धान्तेन स्वर्गस्य एतद्विद्धि द्वय अभावे इयं प्राप्तिर्भवति। द्वयोरपि विध्योः प्रयोजनं वक्तव्यं। स्वर्गविधिना स्वर्गस्य प्राप्तिः अप्राप्तस्य, एवम् अनेन विधिना सर्वेभ्यो ज्योतिष्टोमः इति विधिना तु पाक्षिक नाम यदा अतिव्याप्तिः वक्तव्या तदा तु पाक्षिक अयोगो वक्तव्यः। पाक्षिक अयोगः कीदृशः? अप्राप्तिकरम्बितविरोध्याक्रमणप्रयुक्तः। अप्राप्तिकरम्बितत्वं तस्य विरोधिनः कदा भवेत्? स्वर्गस्य यदा स्वर्गव्यतिरिक्तफलानामपि प्रापकं प्रमाणं भवेत्, तदा एव स्वर्गः अप्राप्तिकरम्बितो भवेत्। तादृश अप्राप्तिकरम्बितस्वर्ग विरोध्याक्रमणप्रयुक्तत्वम् आयाति सर्वेभ्यो ज्योतिष्टोमः इति विधेः। करम्बित नाम तादृश अप्राप्तांश पूरकत्वम् इति कृत्वा पुनरतिव्याप्तिः उक्ता। अस्याः तु वारणम् इदानीं कथं क्रियते इत्युक्तौ अतिव्याप्तेः वारणार्थम् अनिर्धारितांश, तत्र निवेशद्वयं प्राग् उक्तम् आसीत्। एकस्यैव दोषस्य सार्वकाम्यविधौ एव वारणार्थं अप्राप्ति विरोध्याक्रमण प्रयुक्तत्वं वा भवतु अथवा अनिर्धारितांश प्रापकत्वं वा भवतु। इदानीम् अत्र अनिर्धारितांश प्रापकत्वं वक्तव्यं। तर्हि किञ्चित् नैव एवं न इतः परम् अतिव्याप्तिः पूर्वपक्षिणा वक्तव्या पृष्ठ्यषडः बृहद्रथन्तरसामा इत्यत्र। पृष्ठ्यषडहो बृहद्रथन्तरसामा इत्यत्र अतिव्याप्तिः वारिता वा? इदानीम् आपादिता अतिव्याप्तिः वारिता वा? इदानीम् आपादिता अतिव्याप्तिः वारिता वा इति पृच्छन्ति। इयमतिव्याप्तिः एवं वार्यते, विरोधी यः वर्तते सः अप्राप्तिकरम्बितो अपेक्षते। ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यनेन स्वर्गस्य नित्यं प्राप्तत्वं वर्तते। अतः सः अप्राप्तिकरम्बितो नास्ति। अप्राप्तिकरम्बितत्वाभावात् अप्राप्तिकरम्बितविरोध्याक्रमणप्रयुक्तत्वं विरोधी इति सिद्धान्तन्याये एव स्वीकृतः अस्ति इति पूर्वपक्षः। विरोधी इत्युक्ते सिद्धान्तः, सः नियमेन प्रापयति। विश्वजिदधिकरणसिद्धान्तः ज्योतिष्टोमः इति तु स्वर्गान्यफलप्रापकं शास्त्रं। सत्यं। सार्वगामिवाक्यं न। इदानीं ज्योतिष्टोमवाक्यं इदं वर्तते। ज्योतिष्टोमवाक्यं विरोधी इति यदा स्वीक्रियते सः नियमेन प्रापयति, न तु अप्राप्त्या सह। नियमेन प्रापयति, परन्तु तद्वशात् किं भवति? स्वर्गान्यपशूनां पश्वादिफलानाम् अप्राप्तिर्भवति। अप्राप्ति तेषाम् अप्राप्तिस्तु नियता अप्राप्तिरेव जाता। तदस्ति, परन्तु यस्य प्रापणं क्रियते तस्य तु नियतं प्रापणम् अस्ति। अन्यस्य अप्राप्तिः भवतु। तस्य इदानीं अप्राप्तिकरम्बित प्रयुक्त अप्राप्तिर्नास्ति। तदेव सिद्धान्तवाक्यं तत् स्वीकृत्य एव। परन्तु एवं वक्तव्यं स्यात्, यदा इदं विधिद्वयमपि नास्ति, एवं स्वर्गकामवाक्यमपि नास्ति, सार्वकामवाक्यमपि नास्ति, तदैव अयं दोषः। तदा विश्वजिन्याय पूर्वपक्षरीत्या पश्वादिप्राप्तिरस्ति, स्वर्गस्यापि प्राप्तिरस्ति, पाक्षिकतया अप्राप्तिः।
एवं सा पाक्षिकी अप्राप्तिः पूर्वपक्षन्यायेन विश्वजिदधिकरण पूर्वपक्षन्यायेन या अप्राप्तिः सा अप्राप्तिः इदानीं अत्र स्वीकर्तुं शक्यते वा? विरोध्याक्रमणप्रयुक्ता भवति वा? विरोध्याक्रमणप्रयुक्ता तु न भवति। परन्तु यदा स्वर्गकामवाक्यमपि नास्ति इति अस्माभिः चिन्त्यते तदा विरोध्याक्रमणप्रयुक्तत्वं नास्ति खलु अप्राप्तौ। स्वर्गकामवाक्यं प्रवृत्तं चेत् तदानीं विसृजन्यायस्य पूर्वपक्षोऽपि न प्रवर्तते यदा निश्चितत्वात् फलस्य। एवम् अतः एव स्वर्गकामवाक्यमपि न प्रवृत्तं सर्वकामवाक्यमपि न प्रवृत्तं। एवं तर्हि अस्यां दशायां स्वर्गस्य अन्यस्य च पश्वादिफलस्य पाक्षिकी अप्राप्तिरस्ति। तर्हि सा अप्राप्तिः विरोध्याकरणप्रयुक्ता वक्तुं शक्यते वा? न शक्यते। यदि प्रापकप्रमाणं पूर्वपक्षः यः अस्ति विश्वजिदधिकरणे तु इष्टभाव्यकत्वं पुरस्कृत्यैव। तर्हि यत्किञ्चित् इष्टं पशुपुत्रादिकं फलं वक्तव्यं तत्र स्वर्गोऽपि तदन्तर्गतो भवति इति कृत्वा सः प्राप्नोति। तर्हि अस्य सार्वकाम्यवाक्यस्य विरोधी अपेक्षते स्वर्गः एव, यतोहि तस्य प्रापकं प्रमाणं वर्तते इति कृत्वा तदभावं कृत्वा चिन्ता प्रवर्तते इति कृत्वा तदेव विरोधिपदेन अस्माभिर्ग्राह्यम्। तर्हि तादृशविरोध्याक्रमणप्रयुक्तिः अस्य पाक्षिकत्वे अस्त्येव खलु पश्वादीनाम्। एवञ्च विरोध्याक्रमणप्रयुक्त अप्राप्तिः सा भवति। तत्प्रापकत्वं सार्वकाम्यविधेः, स्वर्गप्रापकत्वं भो अत्र गुरूणां शब्दः सम्यक् श्रूयते वा? श्रूयते। किमर्थं पृच्छामः इत्युक्ते वयम् इदानीं किञ्चित् स्क्रीन् कृत्वा प्रथमतः परीक्षा क्रियते सम्यक् प्रवर्तते वा इति। तर्हि भवतां तत्र स्क्रीन् मध्ये स्थापितम् एकं मैक् अस्ति, सर्वेषां ध्वनिः श्रूयते वा इति? श्रूयते, सम्यक् श्रूयते। विरोध्याकरणप्रयुक्तत्वमिति यस्माद् आनीयते तस्मात् विरोधी इति शास्त्रं यत् उच्यते। इदानीं विश्वजिन्यायस्य विश्वजिदधिकरणपूर्वपक्षन्यायः यदा चिन्त्यते तदानीं स्वर्गकामवाक्यस्य अभावं कृत्वा न चिन्तनीयं। कुतः विरोधी इति यस्माद् उक्तं तस्मात् विरोधिप्रमाणं किञ्चित् अपेक्षितमेव। अतः विरोध्याकरणप्रयुक्तत्वं कुत्र अप्राप्तो वक्तुं न शक्यते किल। स्वर्गकामवाक्यं स्थितं विश्वजित् पूर्वपक्षन्यायोऽपि प्रवर्तते। सः स्वर्गविरोधिनां पश्वादीनां प्राप्तिं कारयति, एवं वा? स्वर्गकामवाक्यं वर्तते चेत् तदानीं फलाकाङ्क्षा नास्ति, अनेनैव वाक्येन पूरिता इति कृत्वा पुनः विश्वजिन्यायपूर्वपक्षः न प्रवर्तते। एवम् अतः तत्तु पिधानं नाम तद् अभावमेव कृत्वा चिन्तयित्वा वक्तव्यम्। इदमस्ति ज्योतिष्टोमस्य किं फलमित्यपेक्षायां यदि प्रथमतः विश्वजिन्याय एव प्रवर्तते, न्यायः नियमेन स्वर्गमेव प्रापयति। इदानीं ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यमपि किमर्थम् इति पर्यालोचनीयम्। यदि विश्वजिन्यायः प्रवर्तते तर्हि विश्वजिन्याय एव इदानीं विरोधि। इदानीं सर्वेभ्यो ज्योतिष्टोमः इति वाक्येन यत् फलं प्राप्यते तत् फलं विश्वजिन्यायपूर्वपक्षरीत्या लब्धुं शक्यते वा न वा? लब्धुं शक्यते। लब्धुं शक्यते, परन्तु पाक्षिकतया एव लब्धुं शक्यते। परन्तु पाक्षिकतया लभ्यते चेदपि तत्र स्वर्गवाक्यं यदा प्रवर्तते, ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यम् अस्ति चेत् तदानीं विश्वजिन्यायस्य पूर्वपक्षन्यायः प्रवर्तते वा? न प्रवर्तते। यतः अनुक्तफलानां यत्र फलाकाङ्क्षिणां
फलार्थं आकाङ्क्षा वर्तते तदा एव खलु तत् तदा एव एवं। निर्दिष्टफलकस्तरे नापेक्षते हा। तर्हि निर्दिष्टफलक अत्र अस्य विरोध्याक्रमणप्रयुक्त अप्राप्तांशप्रापकत्वं अस्ति सर्वकाम्यवाक्यस्य वर्तते वर्तते। इति कृत्वा अतिव्याप्तिः वारणाय अप्राप्तिकरम्बितप्राप्तिकत्वं विरोधिनि निविष्टम् क्रमेण निवेशनं तदा भवति। एवम्। अस्य पुनः पृष्ठ्यषडः एवं निवेशे तु वारणं भवति परन्तु पृष्ठ्यषडः बृहदन्तरसामा इत्यत्रापि कश्चन प्राप्तौ क्लेशः अस्ति एव अहं निरूपयामि। समयविषये किञ्चित् दशनिमेषेषु समापयति वा? भवतु। तर्हि अहम् अत्र अनिर्धारितांशमादाय अग्रे एतादृश दूषणानां सङ्ग्रहः वर्तते परन्तु एतेषां दूषणानाम् अनुगमः अस्माभिः अननुगमम् आदाय अव्याप्तयः अनुगमम् आदाय परिहारः इति नापेक्षते क्वचित् अवस्थापनं तावदेव विधिरसायनस्य कौस्तुभोक्तपरिहारः कः? सः कौस्तुभोक्तपरिहारः अत्र बहुत्र तु कौस्तुभे इदानीम् इदं वाक्यं यदि सोमन्न विन्देत् पूतिकान् अभिशृणुयात् इत्यत्र वारणाय विशिष्टा रीतिः उक्ता। यदि सोमन्न विन्देत् पूतिकान् अभिशृणुयात् इत्यत्र भवता किमुक्तं पाक्षिके अप्राप्तिः एव नास्ति यतोहि तद् मन्दसदृशं वर्तते इति। कुतः इत्युक्तौ सुसदृशन्यायप्रवृत्तौ इदं न प्राप्तं भवति पक्षे अपि। अत्र किं प्रमाणं सुसदृशन्यायप्रवृत्तेः प्रागेव इदं वचनं प्रवर्तते चेत् तदा अस्य वचनस्य पूतीकप्राप्तिः वक्तुं न शक्यते प्रयोजनं यतोहि पूतीकप्राप्तिः तु आक्षेपेण भवति। सुसदृशन्यायो न प्रवर्तते सोमानां प्राप्तिर्नास्ति सोमस्य अभावो वर्तते अतः द्रव्यसाकाङ्क्षत्वात् सदृश इति नैव वक्तव्यम्। इदानीं यस्य कस्याचित् द्रव्यस्य प्राप्तौ सत्यां पूतिकानामपि पक्षे प्राप्तिः वर्तते तथा च पूतिकानां पक्षप्राप्तिः वक्तुं शक्यते इति कृत्वा तादृश अप्राप्ति नाम अयोगव्यावृत्त्यर्थम् इदं शास्त्रं प्रवर्तते। अस्य नियमविधित्वं संरक्षितुं शक्यते इत्येकम्। हिरण्यगर्भसमवर्तताग्रे इत्यत्र भवता दोषो उक्तः कस्यापि पक्षे प्राप्तिर्नास्ति। तत्र उच्यते सर्वे द्रव्यविधयो नियमविधयः इति औत्सर्गिकं भवतु। अयं प्रवादः हीशादिविषयो भवतु। अस्य तु यतोहि लिङ्गात् अपि प्राप्तिर्नास्ति अतः ऐन्द्राकारे भवता न्यायतौल्यात् अत्र इखेत्वा इत्यादि स्थलेषु निवेशः कृतः। एतेषां नियमादृष्टजनकत्वेन इदानीम् ऐन्द्रागारस्य नियमादृष्टजनकत्वं प्रकृतौ क्लिप्तम् इति कृत्वा तत्र अस्य नियमादृष्टजनकत्वसाम्यात् भवता अस्य नियमविधित्वम् उच्यते परन्तु स्वरूपतः अयम् अपूर्वविधिरेव भवतु। अन्यत्र स्थले नियमविधित्वं स्वीकुर्मः यत्र पाक्षिक अप्राप्तिः वर्तते सम्यक् निरूपयितुं शक्यते। अतः अस्य अपूर्वविधित्वे तेषाम् इष्टापत्तिः वर्तते इयम् अतिव्याप्तिरेव नास्ति। परन्तु अत्र नियमादृष्टं न पुरस्क्रियते चेत् हिरण्यगर्भसमवर्तताग्रे इत्ययं मन्त्रः कस्मिन् आधारे विधीयते इति कथं निश्चयः? यदा आधारमाधारे इति इत्येव द्वितीय ऐन्द्राधारे एव मन्त्रजन्यनियमादृष्टं कृतमस्ति इत्येतद् आश्रित्यैव अत्र हिरण्यगर्भमन्त्रः तत्रैव विधीयते इति निर्णयः क्रियते। यदि मन्त्रनियमविधिर्नास्ति चेत् नियमादृष्टस्यापि ज्ञापकं न स्यात्। प्रकृतौ भवतु खलु नियमादृष्टं तदाश्रित्यैव वायव्यपशौ हिरण्यगर्भसमवर्तताग्रे इत्ययं मन्त्रः ऐन्द्राधारे एव विधीयते इति अस्माभिः निर्णयः कर्तव्यः खलु। यदि अयं विकृतिस्थेव खलु हिरण्यगर्भसमवर्तताग्रे इति विधिस्तु विकृतौ वर्तते। वायव्यपशौ प्रकृतिदृष्टान्यथा प्रकृतिदृष्टन्यायेन निवेशः क्व कल्पनीयः इति एतत्
एतन्मात्रार्थं तस्य नियमविधि तत्र नियमविध किं नियमादृष्टजनकत्वं दृष्टम् उत्तराधारे, अतः अत्रापि तत्रैव निवेशः भवतु। प्रकृतौ अस्ति, विकृतौ यद्ययम् अपूर्वविधिः स्यात् हिरण्यगर्भोक्ताग्रैः, तर्हि मन्त्रलिङ्गानुसारेण प्रथमाधारे एव अयं विहितः स्यात्। यतः प्रकृतौ यत् नियमः दृष्टमस्ति तन्नियमादृष्टम् अनेन जननीयम् इति निर्बन्धो नास्ति। इदम् एवं च प्रकृतौ प्रथमः आधारः अमन्त्रकः प्राजापत्यः आधारः, वायव्यपशौ तु विशिष्य प्राजापत्याधारे हिरण्यगर्भसमवर्तताग्रे इति मन्त्रो विधीयते इति अस्तु। एवमस्ति अप्राकृतकार्यकारित्वं महाभूषति कृत्वा अत्र अपूर्वविधित्वस्वीकारेऽपि नियमविधित्वं मास्तु। अपूर्वविधित्वस्वीकारेऽपि नियमविधित्वं मास्तु। अपूर्वविधित्वस्वीकारेऽपि अप्राकृतकार्यकारित्ववारणाय नियमादृष्टजनकत्वं कर्तुं अपूर्वविधित्वस्वीकारे नियमादृष्टम् अप्राकृतकार्यकारित्वम् इति कथम् आयाति? कथञ्चित् प्राप्तिरस्ति चेदेव अप्राकृतकार्यकारित्वं वारयितुम् अस्माभिः नियमविधिः इति कल्प्यते। अपूर्वविधिस्थले तु अपूर्वमेव खलु। इदानीं प्रकृतितः प्राप्तिम् अनपेक्षैव विधिः इति भविष्यति। ऐन्द्राधारांशे अपूर्वविधिः, मन्त्रांशे नियमविधिः मास्तु वा? ऐन्द्राधारस्तु प्राप्त एव, तदंशे विधिर्नापेक्षते। न, मन्त्रस्य ऐन्द्राधारसम्बन्धांशे अपूर्वविधिः। नियमत्वं कथम् इत्युक्तौ प्रकृतियागे ऐन्द्रागारसम्बन्धितया खलु मन्त्रः नियमादृष्टम् आजनयति इति कृत्वा तदंशे नियमविधित्वं भवति। अत्यन्त अप्राप्तिः तावत् ऐन्द्रागार आश्रित्य न भवति किल, इत्यंशेन अपूर्वविधित्वं। पाक्षिकप्राप्तिस्तु उभयत्र वर्तते। केवलं वाक्यं चिन्तयामश्चेत् उभयत्रापि आधारयोः प्राप्तिः वक्तुं शक्यते। मम शङ्का वर्तते, अयं विधिः नियमविधिर्भवेत्, नियमविधेर्लक्ष्यः भवेत् उत अपूर्वविधेः? खण्डदेवाचार्य खण्डदेवाचार्यः अपूर्वविधित्वम् अत्र अस्तु, नियमविधिर्लक्षणं नास्ति चेत् क्लेशो नास्ति। परन्तु अपूर्वविधित्वं यदि स्वीक्रियते तर्हि प्रथमाधारे एव अयं मन्त्रः विधेयः स्यात् इति पूर्वपक्षः कथं खण्डनीयः? अपूर्वविधिरपि किञ्चित् लाघवम् लाघवं पुरस्कृत्य गन्तव्यम्। अपूर्वविधित्वम् अस्ति तत् अप्राप्तप्रापणांशे भवतु। परन्तु यदि अक्लुप्तादृष्टजनकत्वं स्वीक्रियते चेत् गौरवं, तदपेक्षया प्रकृतिदृष्ट नियमादृष्टजनकत्वेन लाघवं खलु। यतः अपूर्वविधिरपि अयम् आघारमाघारयति इत्येव अस्ति, विशिष्य आघारविशेषस्य निर्देशो नास्ति। तर्हि विषयविशेषे अस्य परिसमापनं कर्तव्यं चेत् अस्माकमेव कार्यं, तत्र लाघवमेव परीक्षणीयं। यत्र मन्त्रजन्यम् अदृष्टं क्लुप्तं तत्रैव तमेव आघारम् अयं सङ्गृह्णाति। उपकारपृष्ठभावेनैव अतिदेशो वक्तव्यः। उपकारस्तु अपूर्वविधिश्च अतिदेशचिन्ता एव नास्ति। अतिदेशचिन्तां कृत्वा वक्तुं न शक्यते। तत् प्रकृतौ कथमस्ति इति विचारस्य इदानीं प्रसक्तिर्नास्ति। अपूर्वविधिः इत्युक्ते प्रकृतितः प्राप्तं नियमयति इति नास्ति, नूतनं विधत्ते इत्येव। नूतनं विधत्ते इति स्वीकारेपि इदं पर्यालोचयितुं शक्यते इति, परन्तु पर्यालोचनं कथमिति पुनः चिन्तनीयं। न्याय्यं न वा इति तु गुरुचरणैरेव वक्तव्यम्। यतोहि लाघवं पुरस्कर्तुं शक्यते। मन्त्रजन्यं नियमादृष्टं क्लुप्तमिति कदा? प्राकृतमेव किञ्चित् प्राप्तं चेदेव खलु। यदि प्राकृतं नैव प्राप्तं, शुद्धः अपूर्वविधिरयं, तर्हि प्राकृतं प्राप्तमित्यालोच्य या चिन्ता अस्माकं बुद्धौ आगता सा सर्वापि त्यक्तव्या भविष्यति। प्रत्याम्नानम् यत्र अस्ति तत्र अपूर्वविधिः वा? प्रत्याम्नानस्थले इदानीं प्रकृतौ अपूर्वविधिर्भवति चेत् तत्स्थाने अन्यत् विधीयते चेत् अपूर्वविधिः। प्रकृतौ नियमविधिश्चेत् अत्रापि नियमविधिरेव। मन्त्रः आधारमन्त्रः तावत् प्रकृतौ नियमविधिः आसीत्, अत्र तु अपूर्वविधित्वं स्वीक्रियते खण्डदेवाचार्येण। मन्त्राणां प्रयोजनं तु अर्थस्मरणम्, अर्थप्रकाशम्। अर्थप्रकाशनं केनापि उपायेन सम्भवति इति कृत्वा मन्त्रनियमः अर्थप्रकाशः। तर्हि अत्रापि मन्त्राणाम् अर्थप्रकाशकतया एव विधानं वक्तव्यम्।
तत्तु तस्य अदृष्टं प्रयोजनं वक्तव्यं तर्हि अयं नियमविधिः स्यात् परन्तु अपूर्वविधिर्भवतु इति अङ्गीकर्तॄणां प्रकाशनमपि मते अत्र न सम्भवति प्रकाशनं अतः नास्ति मन्त्रः हिरण्यगर्भ इति मन्त्रार्थमेव पठ्यते इति वक्तव्यं प्रथमतः अपूर्वविधिः मन्त्रवत् तर्हि प्रथमाघारे कथं न किमर्थं न प्राप्नोति? सत्यं प्रथमविधौ स्वीक्रियते चेत् नियमविधिः भवितुमर्हति गुरुचरण कुतः प्रथमाघारस्य मन्त्रः नास्ति देवता प्रजापतिदेवता मन्त्रः नाम दृष्टविधया स्मारयितुं शक्नोति अवश्यम् अपूर्वविधित्वम् इन्द्राघारसम्बन्धितया स्वीक्रियते चेदेव सिद्ध्यति कुतः हिरण्यगर्भ इति मन्त्रः इन्द्रं प्रकाशयितुं न समर्थः परन्तु सः इति कृत्वा निर्णयः अपूर्वविधिः कथं स्यात् इति अपूर्वविधित्वं मास्तु परन्तु अपूर्वविधिरेव स्यात् तदानीमपि तदेव खण्डदेवस्य इष्टः तर्हि अपूर्वसित्वनिर्णयोऽपि दुष्करः दुष्करः भोदुक्तरीत्या विचार्यते तर्हि यः स्वयं तत्र अर्थप्रकाशनद्वारा यत्र मन्त्रः लिङ्गविधया विनियोगं लभते तत्रैव सः प्रवर्तते इदानीं तद् उल्लङ्घ्य इन्द्रप्रकाशन असमर्थत्वं वक्तव्यम् असमर्थत्वम् अस्ति खलु अस्ति इन्द्रप्रकाशन असमर्थस्य अस्य ऐन्द्रे आघारे विनियोगः कर्तव्यः चेत् किं विधे सामर्थ्यम् अस्ति शब्दः एव नास्ति तत्र आघारम् आघारे इत्यस्ति न्यायेन प्रवर्तनीयं कः न्यायः तत्र न्यायः अस्ति किल इत्युक्तौ यस्य आघारस्य मन्त्रजन्यम् अदृष्टं क्लुप्तमस्ति तस्य सम्बन्धो नास्ति इदानीं तर्हि नियमविधित्वं वक्तव्यम् एवमस्ति यदि मन्त्रः प्रथमाघारे विधीयते तदा अयं नियमविधिरेव भवतु परन्तु नियमादृष्टम् अतिरिक्तं कल्पनीयं स्यात् यदा प्रकृतौ प्रथमाघारे नियमादृष्टं न क्लिप्तमस्ति द्वितीये आघारे यदि विधीयते अथ च अयं नियमविधिः तदानीं नियमादृष्टम् अक्लिप्तं कल्प्यते इति न द्वितीयाघारपद्धत्या नियमादृष्टं प्रकृतौ अपि क्लिप्तमेव अस्ति परन्तु इदानीं प्रकृतितः अङ्गानाम् अतिदेशाभावे तस्य तदंशे अतिदेशो नास्ति चेत् सर्वं नियमविधित्वस्वीकारे इदं सङ्गच्छते पूर्वविधित्वस्वीकारे नियमविधित्वस्वीकारे कथं वारणमिति मम बुद्धौ अस्ति एवं प्रथमस्य वारणं कथं भवति परम् अपूर्वविधित्वस्वीकारे तर्हि प्रथमाघारे एव अयं मन्त्रः अपूर्वः विधीयताम् यत्र खण्डदेवाचार्याणां का युक्तिः स्यात् इति आलोचनीयम् इदानीं झटिति नास्ति अत्र तु ग्रन्थे न निर्दिष्टं नापि प्रभावल्याम् अस्ति प्रभावल्यामपि केवलम् इदमेव उक्तं यत् मम लक्षणे नाम स्वकीयलक्षणे तस्य निवेशो भवति इति कृत्वा तस्य नियमविधित्वाग्रहो वा अथवा सर्वे द्रव्यविधयो नियमविधयः इति प्रभातमाश्रित्य तस्य नियमविधित्वं वा इति मास्तु यदि प्राप्तिः नास्ति चेत् अत्यन्ताप्रापकत्वात् अपूर्वविधित्वमेव भवतु परन्तु अयम् अंशः न चिन्तितः इदानीम् इतः परमेव अस्मिन् अधिकरणे तथा निर्णयस्तु करणीयः खलु द्वितीयाघारे एव अयं मन्त्रः विधीयते इति किं करणीयम् नियमविधित्वाश्रयणे तत् सिद्धान्तनिर्णयः सुलभः आधारद्वयमपि प्रकृतितः आगतम् आघारपृष्ठभावेन प्रथमाघारे मौनं द्वितीयाघारे मन्त्रश्च आगतः इदानीं वायव्यपशुयागे एव कश्चन मन्त्रः आघारमाघारे इति सामान्यरूपेण आघारं पुरस्कृत्य विहितः इदानीं प्राकृत प्रथमाघारीय मौनं बाध्य प्रबाध्य अयं हिरण्यगर्भमन्त्रः आगच्छति वा गौरवं प्राकृत द्वितीयाघारम् आश्रित्य यः मन्त्रः प्राप्तः तं मन्त्रं बाधित्वा हिरण्यगर्भमन्त्रः तत्र विधीयते चेत् लाघवम् इदं नियमविधिलाघवं पुरस्कृत्य नियमविधित्वपक्षे एव इदं चिन्तनं सम्भवति इति नियमविधित्वपक्षे सम्भवति किल इदानीं वाचनिकः यः मन्त्रः वर्तते तस्य मन्त्रस्य द्वितीयाघारीय देवताप्रकाशनं सम्भवति वा न वा इति पर्यालोचयामश्चेत् न सम्भवति किल न सम्भवति परन्तु उत्करे वादिनम् आसादयति इत्यादिवत् तत्र परिधिप्रतिम्नश्चवत् कल्पनीयम् इति यद्यपि तथापि न्यायतोल्यात् तर्हि इदानीम् अपूर्वं प्राप्तेः प्राप्त्यंशे एव आत्यन्तिकत्वं सर्वं मन्त्रस्वरूपस्य प्राप्तिः मन्त्रस्वरूपस्य इत्युक्ते हिरण्यगर्भ इति मन्त्रस्वरूपस्य द्वितीयाघारे आत्यन्तिकी अप्राप्तिः वर्तते अस्त्येव एवम् इति कृत्वा अपूर्वविधिलक्ष्यत्वं भवतु इति खण्डदेवाचार्येण आनीतं भवति परन्तु खण्डदेवाचार्य मते
अपूर्वविधेः पृथक् लक्षणं नास्ति नियमपरिसंख्या व्यतिरिक्तफलको एतेषां तथैव विधिरसायनं तथैव कृतं नियमविधौ नियम्यं किमिति अतः उक्तं परिसंख्या इति पूर्वं तत् भिन्नः अपूर्वविधिः तथैव उक्तम् आलोचयामः इतोपि उक्तरीत्या भवति किल गुरुजन अपूर्वविधिः पूर्वविधित्वं नाम अयं मन्त्रः केवलं सर्वथा अप्राप्तः तदेव अपूर्वविधिस्थलेपि किञ्चित् लाघवं पुरस्कर्तुं शक्यते रसायने नियम्यस्य या परिभाषा कृता अत्यन्त प्राप्त उदासीन्य भिन्न इति तद्रीत्या अयं नियम्यो न भवति वा मन्त्रः वा मन्त्रः नियम्यः भवितुमर्हति कथमित्युक्ते व्याख्या इदानीं मया क्रियते। ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति विधाने सति तदनन्तरं मन्त्रगतस्य इन्द्रपदस्य अग्निपदतया अर्थवर्णनं क्रियते चेत् तदानीं किं तत्र इन्द्र अग्निप्रकाशकत्वं मन्त्रस्य आगच्छति तद्वदेव मन्त्रस्यापि ऐन्द्रिय आकारे विनियोगे इन्द्रप्रकाशकं क्रियते चेत् वृत्त्यन्तरेण वक्तव्यं पुनः अत्र दृष्टं फलं लभ्यते तदस्ति परन्तु तत्करणे गौरवात् प्रथमे एव तत्तु इदानीं विचारणीयं नाम तत्करणे अतीव गौरवं वर्तते इति विचार्य प्रथमाघारे एव मन्त्रः विधीयते चेत् इदं गौरवम् अत्र न भवति लाघवमस्ति एतादृशचिन्तनं नापेक्षते तर्हि एतत् कदा अस्माभिः सुलभतया इयं समस्या कथं समाधातुं शक्येत यदा नियमविधिः इति स्वीक्रियते तदा नियमादृष्टं नूतनं न कल्पनीयं द्वितीयाघारे दीप्तमस्ति मात्रमात्रस्य जनकत्वं कल्प्यते चेत् पर्याप्तम् इति रीत्या सुलभं भाति परन्तु तत्तु नियमविधि अदृष्टकल्पना कृतं गौरवम् इदानीं तु शब्दस्य अर्थान्तरकल्पना कृतं गौरवं न परिचिन्तनीयं वा इति प्रथमाघारे चेत् शब्दस्य शक्त्या एव तत् प्रकाशकत्वं लभ्यते तत् प्रकाशनद्वारा विनियोगो भवति इति तत् पुरस्कृत्यकं तदानीं अदृष्टकल्पनं तत् पश्चादिति तत् फलमुखगौरवम् इति अदृष्टकल्पनं तु तूष्णीं कर्तव्ये मन्त्रविनियोगः इदानीं कृतो क्रियते इत्युक्ते तत्र अदृष्टकल्पनं तु फलमुखगौरवम् शब्दस्य तु प्रथमतः वृत्तिः चिन्तनीया तर्हि शक्त्या उपस्थापकत्वम् आनीयते चेत् मन्त्रः अनुष्ठाने वायव्यकोशौ प्रथमाघारे नास्ति खलु प्रथमाघारे शब्दस्वारस्यमस्ति द्वितीयाघारे अदृष्टकल्पना अकल्पनप्रयुक्तगौरव लाघवमस्ति शब्दस्य अर्थ न वा अर्थः किं प्रत्यन्तरस्वीकारकृतं गौरवं तदपेक्षया प्रथमाघारे एव विनियोगः क्रियताम् इति वा तावत् चिन्त्यते चेत् द्वितीयाघारे मन्त्रः क्लुप्तः किल मन्त्रजन्यम् अदृष्टं च क्लुप्तं किल तर्हि मन्त्रस्य देवताप्रकाशनमेव मास्तु अदृष्टार्थ उच्चारणं भवतु द्वितीयाघारे एव इत्युक्ते लक्षणया इन्द्रदेवताप्रकाशनपर्यन्तम् आनीय खलु इदं भवद्भिः साध्यते प्रथमाघारे एव मन्त्रः भवतु इति देवताप्रकाशनं मास्तु किन्तु मन्त्रः उच्चार्यताम् आधारसमये अतः वृत्त्यन्तरेण देवताप्रकाशनपर्यन्तं न गतमिति भवेत् किल द्वितीयाघारे निवेशाय इदमेव वक्तुं शक्यते प्रकृतौ तस्यैव एकम् अदृष्टं यद्यपि तत् नियमादृष्टं परन्तु अदृष्टं क्लिप्तमेकं यच्च मन्त्रजन्यं तच्च मन्त्रजन्यम् अदृष्टम् इदानीं यद्यपि तदत्र नातिदिश्यते अदृष्टं परन्तु नाम उपकारः सः अतिदिश्यते परन्तु उपकारजनकः पदार्थः अस्माभिः अन्यो विधीयते वाक्ये स च पदार्थः अत्र हिरण्यगर्भमन्त्रः इदं स्थलं वेदान्तग्रन्थेपि दीक्षितेन्द्रैः आनीतमस्ति उपजीव्य उपजीवयोगो मध्ये विपरीतं बलाबलम् इति दर्शयतु उपजीव्यस्य प्राबल्यम् इति उत्सर्गः बलाबलं विपरीतमस्ति इति दर्शयितुम् इदं स्थलम् आनीतमस्ति तत्र किञ्चित् चिन्तितम् समापयामः वा अन्तिमम् एकं वाक्यं किञ्चित् एतस्य कूटघटितलक्षणस्य अनन्तरं यद्धर्मावच्छिन्नप्रतियोगिताकाभावाभावत्वं यस्य शास्त्रस्य तात्पर्यविषयतावच्छेदकतापर्याप्त्यधिकरणं तद्धर्मवन्नियमविधित्वम् इति लक्षणे क्रियमाणे
तस्य शास्त्रस्य तद्धर्म नियमविधित्वमिति लक्षणे क्रियमाणे पूर्वोक्त सर्व अव्याप्त्यतिव्याप्तीनां वारणं तु भवति यतोहि अव्याप्तिप्रदर्शनं कथं कृतम् अननुगममादाय। इदानीम् अस्माभिः लक्षणे एतादृशं किञ्चित् पदं न प्रयुक्तमस्ति येन अननुगमो भवेत्। अतः यो यः अभावः सः उपायान्तरप्रसक्तिप्रसञ्जितो वा भवतु, उपाय अकरणप्रसक्तिप्रसञ्जितो वा भवतु, सर्वोऽपि उपायः सर्वोऽपि अभावः किञ्च कार्यनियमे यद्धर्मपदेन कार्यं स्वीकुर्मः नाम किं इदानीं योनि उत्तरयोः यदा नियमः क्रियते तदा उत्तरात् तावच्छिन्नप्रतियोगिताकभावाभावमादाय उत्तरानियमः वक्तुं शक्यते। एवं नियम्यप्रवेशो नास्ति लक्षणे इति कृत्वा आत्माश्रयो वा असम्भवादिकमपि प्रायः अत्र न भवति। एवं विशिष्य प्रत्युदाहरणं तु कदाचित् अन्यस्मिन् काले पश्यामः। इदानीं इदं तु लक्षणं स्वातन्त्र्येण कृतम् इत्येव आमाम् उपरि नास्ति। नियमः पाक्षिके सति इति वार्तिकस्य अर्थो न अर्थः इति तु न आमाम् वक्तुं कश्चन अपूर्वः प्रयासः एवमपि नियमशब्दस्य अर्थः अभावाभावः इत्येव। अयोगव्यावृत्तिः नियमः। अयोगव्यावृत्तिः इत्युक्ते अभावाभावः। तर्हि यत्प्रयोगे अभाव अभावत्वं तात्पर्यविषयता पर्याप्त्यधिकरणं समीचीनम्। अत्रैव समाप्यताम्। एवं प्रणमामि। धन्यवादः। मह्यम् अवसरः प्रदत्तः एतदर्थं गुरुचरणेभ्यश्च शिष्यत्वम्। श्रीगुरुभ्यो नमः। भाट्टदीपिकायां तद्व्यपदेशाधिकरणम् अधिकृत्य किञ्चित् उच्यते। तत्र तद्व्यपदेशञ्च इति एकमेव सूत्रम् अस्मिन् अधिकरणे वर्तते। तत्र अस्य अधिकरणस्य विचारविषयवाक्यं वर्तते श्येनेन अभिचरण्यजेत इति वाक्यम्। तत्र संशयः अस्मिन् वाक्ये श्येनेन अभिचरण्यजेत इत्यस्मिन् वाक्ये श्येनपदं वर्तते तत् गुणविधिः उत कर्मणामधेयम् इति संशयः। तत्र पूर्वपक्षः गुणविधिः इति। कथम् अत्र गुणविधिः साध्यते इत्युक्ते नामधेयस्य निमित्तचतुष्टयं वर्तते। तत्र नामधेयत्वे निमित्तचतुष्टयं वर्तते। तत्र आद्यप्रकारः वर्तते उद्भिदाय जेत पशुकामः इत्यत्र उद्भिद शब्दस्य यौगिकव्युत्पत्त्या नामधेयत्वं स्थापितं। तदनन्तरं चित्रया निमित्तं किम्? कानि निमित्तानि नामधेयत्वे? मत्सर्थलक्षण वाक्यभेदात् मत्सर्थलक्षणाभयात् वाक्यभेदभयात् तत्प्रत्ययशास्त्रात् तद्व्यपदेशात् उद्भिदाय इतः परं निरूप्यते। निमित्तत्रयम् एतावता निरूपितं। तत्र उद्भिदाय जेत पशुकामः इत्यत्र मत्सर्थलक्षणाभयात् नामधेयत्वं तत्र स्थापितं। तदनन्तरं चित्रयाय जेत पशुकामः इत्यत्र अग्निशोमयं पशुमालभेद इत्यत्र विधीयमानं पशुमनोद्य चित्रत्वस्त्रीत्वविधाने वाक्यभेदाप्रत्ययः वाक्यभेदभयात् कर्मणामधेयत्वं स्थापितम्। उभयोर्विधाने वाक्यभेदाप्रत्ययः कर्मणामधेयत्वं स्थापितम्। तदनन्तरम् अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्र शब्दस्य कर्मणामधेयत्वं तत्प्रत्ययशास्त्रात् स्थापितं। तत्र मंत्रवर्णेनैव देवता प्राप्तत्वात् देवतायाः प्राप्तत्वात् अत्र कर्मणामधेयत्वं तत्प्रत्ययशास्त्रात् स्थापितम्। अत्र आक्षिप्यते अत्र उद्भिद श्येनेन अभिचरण्यजेत इत्यस्मिन् वाक्ये निमित्तत्रयं पूर्वं यदुक्तं तत् किमपि नास्ति इति कृत्वा
अत्र गुणविधिः एव कथं निरूपयतु निमित्तत्रयं नास्ति इति एवम् अस्मिन् वाक्ये शेनशब्दस्तु पक्षिणी प्रसिद्धः इति कृत्वा अत्र शेनपक्षी एव अत्र गुणः विदित्सितः अस्तु अस्य गुणः चेत् कस्मिन् यागस्य गुणत्वं भवतु इति पृष्टे प्रकृत सोमयागमनोद्य तत्र यदा दग्नेन्द्रियकामस्य जुहुयात् इत्यत्र अग्निहोत्रहोमे एव दधिरूपगुणं विदत्तं तद्वत् अत्रापि अभिचाररूपफलोद्देशेन शेणरूपगुणः विधीयताम् इति एकः पक्षः अथवा अत्र वाक्यभेदापत्तेः विशिष्टकर्मान्तरं वा विधीयताम् इति पक्षद्वयम् दोषः अत्र तेन अभिचारोद्देशेन शेनपक्षी विधीयताम् वाक्यभेदो भवति वा तत्त्वलक्षणः भवति वा न पूर्वमेव सोमयागे इदं विधीयते इति कृत्वा सोमयागे किं विधीयते सोमयागे एव अभिचाररूपफलोद्देशेन शेनः गुणः विधीयते तर्हि सोमयागम् आश्रित्य फलाय गुणविधिर्भवतु भवतु सोमयागम् आश्रित्य इदं फलाय गुणविधिर्भवतु अभिचाररूपफलोद्देशेन शेनः विधीयते इति स्वीकारे वाक्यभेदः लक्षणम् अस्ति वा नास्ति तत्त्वलक्षणं वाक्यभेदः अस्ति वा पञ्चविधप्रकारः स्वीक्रियते पञ्चमविधिप्रकारस्य अथवा विशिष्टकर्मान्तरं विधिप्रकारे न्यूनता भवति अथवा विशिष्टकर्मान्तरं विधीयताम् विशिष्टकर्मान्तरविधिपक्षे कः दोषः विशिष्टकर्मान्तरविधिपक्षे विशिष्टकर्मान्तरमिति किमर्थमुक्तं तदा वाक्यभेदनिवारणं विशिष्टकर्मान्तरविधीयते नोक्तं भवतः सोमयागाश्रितम् आश्रित्य अभिचाररूपफलोद्देशेन शेनगुणः विधीयते विशिष्टकर्मान्तरं वा इति पक्षान्तरं विशिष्टकर्मान्तरमिति पक्षे मत्वर्थलक्षणः भवति वा तर्हि मत्वर्थलक्षणः भयात् नामधेयत्वं कर्तुं शक्यते तर्हि इदं तत्प्रत्यन्यायः मास्तु सम्भवति वा न सम्भवति कुतः रूढशब्देषु मत्वर्थलक्षणः भयात् नामधेयत्वं न वक्तव्यम् शेनः इति रूढशब्दः उद्भिदशब्दवत् नास्ति तस्मात् मत्वर्थलक्षणः भयात् तत्र नामधेयत्वं वक्तुं न शक्यते सोमेन एव तत्र नामधेयत्वम् उच्यते वा न किमर्थं तत्त्वलक्षणैव स्वीकृतः तत्र रूढः प्रसिद्धः तर्हि वाक्यभेदभयात् भवति वा विशिष्टकर्मान्तरमेव उच्यते विशिष्टकर्मान्तरं विधीयते इत्युक्ते वाक्यभेदः नास्ति एव। इदानीम् अत्र शङ्का क्रियते तत्र शेनेन अभिचरण्यजेत इति विधि अनन्तरमेव सत्यमस्ति वा इति चिन्तयतु वा प्रत्यापकमान्यत् शास्त्रमपि तर्हि विशिष्टकर्मान्तरविधानपक्षे भवामः वा एवं तत्र यथा वै शेनो निपत्यादते इदानीं पूर्वपक्षः समापनीयः भवतः। पूर्वपक्षे एव एवं पूर्वपक्षः प्राप्तः तस्मात् विशिष्टकर्मान्तरविधेयं न तु नामधेयम् एवं पूर्वपक्षे प्राप्ते तत्र शङ्का क्रियते पूर्वपक्षे एव यथा वै शेनो निपत्य आदत्ते एवमयं द्विषन्तं भ्रातृव्यं निपत्य आदत्ते इति अर्थवादवाक्यं
वर्तते तत्र अस्य अर्थवादस्य अन्वयो न भवति अस्य अर्थवादस्य विधेः साकम् अन्वयः न भवति अतः कुतः इत्युक्ते स्वस्मिन्नेव स्वस्य उपमा क्रियते इत्युक्ते उपमानमपि तदेव स्वस्य भवति स्वेनैव सः उपमा न सम्भवति स्वस्य स्वेनैव सः उपमा न सम्भवति इति कृत्वा अस्य अन्वयः न भवति इति तदानीं तत्र समाधत्ते अनन्वय अलङ्कारेण तत्र अन्वयः भवितुमर्हति अनन्वयालङ्कारम् अभिप्रेत्य अनन्वयालङ्कारम् अभिप्रेत्य अत्र अन्वयः भवितुमर्हति तत्र तदर्थम् उदाहरणानि अपि तत्रैव दर्शितानि ते तद्विलासा इव तद्विलासाः इति उदाहरणं तत्र दर्शितम् इति कृत्वा अत्र अनन्वयालङ्कारेण अस्य गुणविदित्वं सम्भवति इति पूर्वपक्षे प्राप्ते अत्र प्रकाशे तदेव वाक्यं खलु अनन्वयालङ्कारस्य अत्र अनन्वयालङ्कारः अत्र सिद्धान्तः अत्र अनन्वयालङ्कारः न सम्भवति कुतः इत्युक्ते अर्थवादवाक्ये अत्र कस्मिन् पदे लक्षणां स्वीकृत्य अत्र अनन्वयालङ्कारः वक्तव्यम् इति इदं नियामकं नास्ति इति कृत्वा निगमना नास्ति इति कृत्वा अनन्वयालङ्कारः न सम्भवति तदपेक्षया अनन्वय अलङ्कारो वा उपमा अलङ्कारो वा इति चिन्ता न युज्यते वैदिकवाक्ये अलङ्कारत्वस्यैव प्रसक्ते अलङ्कारस्यैव प्रसक्तत्वम् अतः अनन्वय अलङ्कार न्यायेन योजनम् अथवा उपमा अलङ्कार न्यायेन योजनम् इत्येव एवं खलु भोः आरोपकपुरुषाभावात् सहृदयरञ्जनार्थं प्रयुक्तं वाक्यं चेदेव अलङ्कारविवक्षा अन्यथा अलङ्कार इति न विवक्षणीयम् अलङ्कार अनन्वयालङ्कारस्य योजनं येन क्रमेण भवति तद्रीत्या योजनं शक्यते वा इत्येव विचारः अर्थवादे तत्र निगमना नास्ति इति कृत्वा शेनेन अभिचरन्ति चेत् इत्यत्र शेनशब्दस्यैव गौणीवृत्त्या शेन इव शेनः इति गौणीवृत्तिमाश्रित्य अन्वयः उच्यते चेत् लाघवं भवति इति कृत्वा तत्र अनन्वयालङ्कारः तत्र न सम्भवति तर्हि अस्य कर्मनामधेयत्वं कथं साध्यते इत्युक्ते अनन्वयालङ्काररीत्या योजने गौरवमस्ति अनन्वयालङ्काररीत्या योजने गौरवमस्ति तदपेक्षया अनेकत्र लक्षणा कर्तव्या अतः तदपेक्षया लुप्तोपम सिद्धान्तेपि सर्वस्यापि पदस्य प्राशस्त्यलक्षणा स्वीक्रियते खलु कः विशेषः अस्य पदस्य लक्षणतत्त्वम् इति विनिगमनाङ्गः अनन्वयालङ्कारः न युज्यते इति उपमानार्थमयभावः एव युक्तः इति स्वीकरणं सिद्धान्ते सिद्धान्तेपि तर्हि प्राशस्त्यलक्षणः अस्ति एव सर्वस्यापि पदस्य खलु प्राशस्त्यलक्षणं निगमनाङ्गः एवमेव उक्तं परन्तु पूर्वपक्षेपि सा प्राशस्त्यलक्षणा अस्ति एव सिद्धान्तिनां या प्राशस्त्यलक्षणा सा पूर्वपक्षामपि अस्ति तदपेक्षया प्राशस्त्यलक्षणोपयोगि गुणोपस्थापनाय पुनः अन्या लक्षणा अस्ति इति विशेषः अस्तु तर्हि अस्य कथं कर्मनामधेयत्वं साध्यते इत्युक्ते लुप्तोपमं स्वीकृत्य तत्र शेन इव शेनः इत्यत्र उपमा लुप्यते अतः अस्य कर्मणः नामधेयमेव एवं द्वितीय लुप्तोपमा रीतिं स्वीकृत्य लुप्तोपमा
कृतोपमारीतिमाश्रित्य अत्र कर्मनामधेयम् इति। एवं पूर्वपक्षे चतुर्थविधिप्रकारः आश्रितः दग्धेन्द्रियकामस्य इति चतुर्थविधिप्रकारः आश्रित्य गुणविधित्वं स्थापितम्। अत्र तु चतुर्थविधिप्रकारः कः? दग्धेन्द्रियकामस्य तदुदाहरणं चतुर्विधिप्रकारः इत्युक्ते कः? अन्योद्देशेन तद्विधानं भावना अन्योद्देशेन दात्कर्तकर्णकभावना द्वितीया तत् सिद्धान्ते पूर्वपक्षे अन्योद्देशेन धात्वर्थम् आश्रयत्वेन अङ्गीकृत्य अन्योद्देशेन उपपदार्थकरणः भावना इति कृत्वा पूर्वपक्षापेक्षया अत्र किञ्चित् लाघवमस्ति। यतः शेनेन अभिचरण्यजेत इत्यस्य नामधेयत्वं सिद्धं। कृत्वा विरमः।